सीतापते राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानकी कांत स्मरण जय जय राम राम। हर नम पार्वती पतये हर महादेव। सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सदर साधु मंडली की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अंबरीश सुखशौनक भीष्मदाल्प्यान्
रुक्मांगद अर्जुन वशिष्ठ विभीषणादीन पुण्यानुमान पर वशिष्ठ विभीषणादीन पुण्यानुमान परम भावदान स्मरामि। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। ओम नमो नारायणाय। ओम नमो नारायणाय। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। राधा कृष्णाभ्यां श्री राधा कृष्णाभ्यां नमः। राम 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 राम। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। बाह्यसत्यः स्मरसः सर्वार्थानाम् उपक्रमे यं नत्मकृतज्ञः स्युः तं नमामि गजाननं। द्वौर्भिर्युक्तः चतुर्भिः स्फटिकमणिम् अयमक्षमालां तदाना हस्तेन ऐकेन बद्धं स्थितमपि च सुखं पुस्तकं चापरेण पाशाकुन्तेन्द्रशङ्खस्फटिकमणिनिभा पासमान असमान सामे वाक्तेव देयं निवसतु वदने सर्वदा सुप्रसन्ना। पूजन्तं राम रामेति मधुर मधुराक्षरम् आवृत्य कविताशाखमन्ते वाल्मीकि कोकिलम्। जन्माद्यस्य यतो अन्वयाद्यतरस्य अर्थेषु अविघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजोवारिमृदां यदा विनिमयः यत्र त्रिसर्गो अमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोजितकैतवो अत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिरीश्वरः सत्योहृदि अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं बलं सुखमुखाद् अमृतद्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुवेदम् अभेदकृत्यं तैवायनः विरहगादर आजुहाव पुत्रेदि तन्मयतया तरवो अभिनेदुः तं सर्वभूतहृदयं मुनिम् आनतोऽस्मि यस्मानुभावम् अखिलश्रुतिसारम् एकम् अध्यात्मदीपमदितिदिश्रदां तमोन्तं संसारिणां करुणया आह पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुमुनिनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजंग्रिये। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ஸ்ரீ சீதாராமனுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய ஸ்ரீமத் பாகவத மகாயஜ்யத்தில் இப்போ நம்ம பார்த்தது வந்து வராக அவதாரம் சுருக்கமாக நாம் முடிச்சிருக்கோம். இது மேல் உள்ள பகுதியை நம்ம பார்க்கலாம். பதினான்காவது அத்தியாயம், 3வது ஸ்கந்தம், 14வது அத்தியாயம். அதில் வந்து விதுரர் வந்து விஸ்தாரமாக வராகவதார சரித்திரத்தை போய் ஹிரண்யாக்ஷனுக்கும் பகவானுக்கும் எதுக்காக யுத்தம் ஏற்பட்டது அது விஸ்தாரமாக சொல்லணுன்ட்டு விதுரர் கேட்கிறார். ஆதிதைத்தியனர் கூட ஹிரண்யாக்ஷனுக்கும் வராகமூர்த்திக்கும் எதன் நிமித்தமாக சண்டை ஏற்பட்டது, எதனால் அப்படின்ட்டு விஸ்தாரமாக சொல்ல சொல்லி விதுரர் கேட்கிறார். மைத்ரேயர் சொல்ல போகிறார். அதான் இந்த அத்தியாயம். அப்புறம் வைகுண்டத்தில் பற்றிய வர்ணனை எல்லாம் இந்த அத்தியாயத்தில் வருகிறது. இல்லை திதிதேவி வந்து
திதிதேவி கர்ப்பத்தில் திதிதேவியோட கஷ்யபர் சாயங்கால வேலையில் சேர்றதுனால அவர்களுக்கு அசுரர்கள் பிறக்கிறார்கள் அப்படின்ற விஷயம் இந்த அத்தியாயத்தை சொல்லப்படுகிறது. அது பிறகு 2 புத்திரர்கள் இரண்யகசிபு இரண்யாக்ஷன் உண்டாகிறார்கள். எதனால் உலகமெல்லாம் இருள் சூழ்ந்திருக்கிறதுன்னு தேவர்கள் கேட்ட கேள்விக்கு அவர்கள் வைகுண்டத்தை பற்றி பிரம்மதேவர் வர்ணிக்கிறாரு. அந்த வைகுண்டத்தில் அது அடுத்த அத்தியாயம். வைகுண்டத்தில் ஜெய விஜயர்கள் தான் அந்த இரண்யகசிபு இரண்யாக்ஷனாக பிறந்திருக்காங்கன்ற விஷயத்தை பிரம்மதேவர் விஸ்தாரமாக சொல்ல போகிறாரு அடுத்த அத்தியாயத்தில். இப்போ என்னன்னா திதிதேவி சாயங்கால வேளையில் தவறான காரியத்தில் ஈடுபட்டதுனால அவருக்கு அசுரர்கள் பிறக்கிறார்கள் என்ற விஷயம் இந்த அத்தியாயத்தில் தவறான காரியம் தான். கஷ்யபரிடத்தில் தப்பான எண்ணத்தோடு நெருங்கினால அவருக்கு அசுரர்கள் பிறக்கிறார்கள் என்ற விஷயம் இந்த அத்தியாயத்தில் சொல்லப்படுகிறது. சரி, ஏன்னா சாயங்கால வேலை சிவபெருமான் உலாவுற நேரம், அது மங்களகரமான நேரம். சரி, ஓகே. श्री हरे नमः, श्री हरे नमः, श्री हरे नमः. गोपिका जीवनस्मरण गोविंद गोविंद. अथ चतुर्दशोऽध्यायः. शिशुवाच विसंज्ञ कौसार विनोपवर्णितां हरे कथं कारणसुकरात्मनः पुनः पप्रत्य तमुद्यताञ्जलिः नादितृप्तो विदुरो द्रुतव्रतः न अधितृप्तो विदुरो द्रुतव्रतः. विदुरोवाच देनैव मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदितैत्यरण्याक्षो हद इत्यानुशुश्रुम तस्य च उत्तरतः क्षोणिं स्वदंशाक्रेण लीलया ऐत्यराजस्य ब्रह्मन् तस्मात् हेतुरभुन्मृदः. ऐत्रेवाच साधुविरत् त्वया पृष्टम् अवतार कथं हरेः यत्त्वं पृच्छसि मर्त्याणां मृत्युपाशविषादिनीं ययोत्तनपदः पुत्रो मुनिना गीतयात्मकः मृत्युकृत्यैव मूर्ति अङ्घ्रिम् आरुरोह हरेः पदम् अदात्र अभीतिहासो अयं सुधा मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानाम् अनुपृच्छताम् यत् दाक्षायणी क्षत्रमारीचं कश्यपं पदिम् अपत्यघामार्चकमे सन्ध्यायां हृच्छयार्तिता यष्पाग्निजक्पं पयसा पुरुषं यजसां पदिम् इन्दोचत्यर्थ आसीनम् अज्ञाकारे समाहितम्. पितृवाच येषमां तत्कृतं विद्वन् काम आत्मशरासनः गुणोदि दीनां विक्रम्य रम्भामिव मदङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजापदीनां वर्तन्ते मय्यायुक्ताम् अनुग्रहं पत्तयाप्तुर्मानानां लोकान् आविशते एषः पतिर्भवद्विदो यासां प्रजाया ननु जायते पुरा पिता नो भगवान् दक्षदहित्रवत्सलः कं वृणीत वरं वत्सः यद्यपृच्छत न पृथक् स विदित्वा आत्मजानं नो भावं सन्तानभावनः त्रयोदशाददासां यास्ते शीलमनुव्रताः अदमे गुरुकल्याण कामं पञ्चबिलोचन अर्थोपसर्पणं भूमन् अमोघं हि महीयसि इदां वीरमारिचः कृपणां बहुभाषिणीं प्रत्याह अनुनयन् वाचां प्रवृत्तान् अङ्गकष्मलां येषते अहं विदास्यामि प्रियं वीरु यदिच्छसि तस्याः कामं न कः कुर्यात् सिद्धिस्त्रैवर्गिकी यतः सर्वास्मान् उपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवम् अत्येति जलयानद् यदार्णवम् यामः आत्मनो ह्यर्थं श्रेयस्कामस्य मानिनी यस्यहं स्वतरम् अत्यस्य पुमांश्चरति विज्वरः याम् आश्रित्य इन्द्रियादीन् दुर्जयान् इतराश्रमैः वयं जयेम हेलाभिः दास्यं दुर्गवतिर्यदा न वयं प्रभवस्तां त्वाम् अनुकर्तुं गृहेश्वरी अप्यायुषा वा काच्यनः ये चान्ये कृतकर्तवः अदापि कामं वेदन्ते प्रचात्यः करवाञ्जलं यदा मां नादिवोचन्ते मुहूर्तं प्रतिपालय येषा घोरदमा वेला घोराणां घोरदर्शना चरन्ते यस्यां भूतानि हि भूतेश अनुचराणि हि एतस्यां सात्वि सन्ध्यायां भगवान् भूतभावनः परितो भूतपश्यति विषयनाडति भूतराट् श्मशानचक्रानिलधूलिधूम्र विहीर्ण विद्योत् जडाकलापः अस्माभकुण्डामल रुक्मदेहो देवस्त्रिभिः पश्यति देवरस्ते न यस्ति लोके स्वजनपरो वा आद्यर्थतो नोद कश्चित्
कश्चित् विगार्क्यः वयं हृदयस्यश्चरणाववित्तम् आशास्महे अचां वद भक्तभोगाम् यस्याणपत्याचरितं मणीषिणु प्रणन्त्यविद्या बडलं विभुत्सवः निरस्तसाम्यादिशयो अभियस्वयं विशासचर्याम् अचरद्गदिक्सदाम् असन्तु यस्याचरितं हि हि दुर्भगाः स्वात्मरतनस्या अविदशः समीहितं तैर्वस्त्रमाल्याभरणानुलेपणे स्वभोजनं स्वात्मदयोबलालितं ब्रह्मादयो यत्कृतसेतुपाल यत्कारणं विश्वमिदं च माया आज्ञाकरी तस्यः पिशाचचर्याम् अहो विभुम्नश्चरितं विडम्बनं मैत्रेयवाच शैवं संविदिते वत्र मन्मदोन्मदितेन्द्रियां चक्राः वासो ब्रह्मऋषिर्ऋषिलीव गतत्रवा स विदित्वाद भाग्यायास्तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसि दयादोपविवेशः अधोपस्पृश्य सलिलं प्राणानायं च वाक्यतः ध्यायञ्च चापविरजं ब्रह्मज्योतिस्सनातनं यदिस्तु क्रीडिता तेन कर्मावत्येन भारत अवसङ्गम्य विप्रशिम् अधोमुख्याप्यभाषत इत्युवाच मामे गर्भमिमं ब्रह्मन् भूतानां वृषभो वदित् वृत्रः पतिर्हि भूतानां यस्या कर्मम् हंहसं नमो रुद्राय महते देवाय उक्राय मेरुषे शिवाय न्यस्तदण्डाय कृतदण्डाय मन्यवे तनप्रसिदतां वामो भगवान् पूर्वनुग्रहः व्यातस्याप्यानुसंज्ञानं स्त्रीणां देवसदिपदिः मैत्रेवाच स्वसर्गस्य आशिषां लोक्याम् आशासानां प्रवेपदिं निवृत्तसन्ध्यानियमो वाद्यामाह प्रजापतिः कश्यपोवाच अप्रायत्यात्मनस्ते दोषान् मौहूर्तिकादत मन्निर्देशादिचारेण देवानां चादिहेरणात् भविष्यदस्तव अवत्रौ अवत्रे जाडरादमो लोकान् सवाणां स्त्रीं चण्डी मुहुराक्रन्दयिष्यतः प्राणिनां हन्यमानानां दीनानाम् अकृतागसां स्त्रीणां निगृह्यमानानां कोऽपि महात्मसु तथा विश्वेश्वरः कृत्वा भगवान् लोकभावनः हरिष्यद्य अवदिद्यासो यदात्रीं शतपर्वतृक् पितृवाच पदं भगवता साक्षात् सुनावो उदारबाहुना आशासे पुत्रयोर्मह्यं मा कृत्तात् ब्राह्मणात् विभो न ब्रह्मदण्डरक्तस्य न भूतपयतस्य च नरकश्च अनुगृह्णन्ति यां यां योनिमसौ गतः कश्यपोवाच कृतशोकानुतापेन सत्यप्रत्यपमर्शनात् भगवद्गुरुमाणश्च भवे वैयविचादरात् पुत्रस्यैव पुत्राणां भविदैक सदां मदः दास्यन्ति अत्यशः भगवत्यशसा समं योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवः निर्वैरादिभिरात्मानं यश्चिलमनुवर्तितं यत्प्रसादादितं विश्वं प्रसीदति यथात्मकं स स्वदृक् भगवान् यस्य दोष्यते अनन्यदृशा सवे महाबाहवदो महात्मा महानुभाव महदा महिष्ठः प्रवृत्तभक्त्या स्यनुभाविदाशये निवेश्य वैकुण्ठमिमं विहास्यति अलम्बडः गुणाघरो हृष्टपरत्यपव्यदितो दुःखिरेषु अबुधशत्रुर्जगतः शोकहर्ता नैरागिकं तापं विवोढराजः अन्तर्बहिश्चामड अब्जनेत्रं स्वपुरुषेच्छानुगृहीतरूपं भौत्रस्तपस्वी ललनाललामं द्रष्टः परत्कुण्डलमण्डिताननं मैत्रेयवाच तत्त्वा भागवतं पौत्रम् अमोदत विदिर्स्पृशं पौत्रयोश्च पदं कृष्णात् विदित्वा आसीत् महामनाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे तृतीय कश्यप संवादे चतुर्दशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकार्चनस्मरणं गोविन्द गोविन्द अथ पञ्चदशोऽध्यायः मैत्रेयवाच प्राजापत्यं तु तद्देजः परतेजो हनं तिथिः हतारकवर्षाणि शतं सङ्गमणा सुरातनात् लोके तेन हदा लोके लोहपाल हदोजसः न्यवेदयन्त्यस्वसृजः त्वान्त व्यधिकरं दिशां तेजो मम एतद्विभोः व्यक्तः संव्यक्तः तत्त्वयं कृशं न ह्यव्यक्तं भगवतः कालेन स्पृष्टपत्मनः देवदेव जगत्तादलोकनाथ शिखामणे परेशाम् अपरेशं त्वं भूतानामसि भाववित् नमो विज्ञानविद्याय मायेदम् उपेयुषे गृहीतगुणभेदायः नमस्ते अव्यक्तयोनये यद्वनन्येन भावेन भावयेत्यात्मभावनम् आत्मनि प्रोदभवनं परं स सदात्मकं देशमस्वक्वयोगानम यतस्वासेन्द्रियात्मनां तप्तयुष्मत्प्रसादानं न कुतश्चित् पराभवः यस्य वाचः प्रजा सर्वाः गावस्तन्द्येव यन्द्रिताः हरन्ति मायातस्तस्मै मुख्याय ते नमः सत्त्वं यतस्वतनुषं भूमस्तमसा रक्तकर्मणाम् अधप्रतयया दृष्ट्यः आवण्णान् अर्हशिक्षितं एष देव तेजगर्भः ओजः कश्यपमर्पितं यतस्तिमरयन् सर्वः वर्तेदम् अग्निरिवैदसि मैत्रेयवाच स प्रहस्य महाबाहो भगवान् शब्दगोचरः
तच्च षष्ठात्मभूत आत्मभूत देवान् प्रीणन रुचिरया गिरा ब्रह्मोच मानसा मे सदा युष्मत् पूर्वजः सनकातयः शेरुर्विहाय स लोहं लोकेश विगतस्पृहः ब्रह्मोच मानसा मे सदा युष्मत् पूर्वजः सनकातयः शेरुर्विहाय स लोहं लोकेश विगतस्पृहः एकदा भगवतो वैकुण्ठस्य अमरात्मनः ययुर्वैकुण्ठनिलयं सर्वलोक नमस्कृतं वसन्ति यत्र पुरुषः सर्वे वैकुण्ठमूर्तयः ये अनिमित्तनिमित्तेन धर्मेण आराधयन् हरिं यत्र चात्यः पुमाणास्ते भगवान् शब्दगोचरः सत्त्वं यष्टप्य गर्जं स्वानं न मृडयन् वृषः यत्र नैषेयसं नाम वनं कामद्दुःखैत्रमैः सर्वत्र विप्राजित् कैवल्यमिव मूर्तिमत् वैमानिका सललना चरितानि यत्र गायन्ति लोहश्रमणक्षपणानि मत्तुः अन्तर्जले अणुविकसन्न मधुमातवीनां गन्तेन खण्डित धियो अप्यनिलं क्षिपन्तः पारावतान्यव्रतसारस्य चक्रवाह आद्युः हंस शुगदिर्बर्हिणां यः ओलाहलो विरमदे अचिरमात्रमुच्चये भृङ्गादिव हरिकदामिव गायमाने मन्दारकुन्दकुलभोत्पल चम्बहार्न पुन्नाग नाग बहुलाम्बुजपारिजातः गन्धे अर्चिते तुलस्याभरणेन तस्य यस्मिन् स्तवः सुमनसो बहुमानयन्ति यत्सङ्गलं हरिपदानादिमात्रदृष्टे वैदुर्यमारगत हेम वमयैर्विमानिः येषां पृथक्खलितरः स्मितसोऽपि मुख्याः कृष्णात्मनं न रज आदुरुत्स्मयात्यैः श्रीरूपिणि पणयति चरणारविन्दं लीलाम्बुजैन हरिसत्मनिमुक्तदोष संरक्षते स्फटिककुट्य उपेदहेम्नि सम्मार्जतीमत यदनुग्रहणे अन्ययत्नः वाविषविद्रुमतडास्मामुर् अमलामृताप्सु प्रेष्यान् विधान् यजमनेः तुलसीवीरीशम् आप्यच्यते स्फलकमुण्ड समीक्ष्य वक्त्रमुच्चेषितं भगवदेत्ति मदाङ्ग यत्श्रीः यन्न विजन्त्य अहविदो रचनानुबाधाः शृण्वन्ति ये अन्यविषया कुहताम् अधिग्निः यास्तुस्ततः हतपखैर्नृभिरार्तसारा तांस्तान् श्रीवन्ति अशरणेषु तमत्सहन्त ये अप्यर्थितामपि शनो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयमसहधर्म यत्र नाराधनं भगवतो विदरन्त्यमुष्य सम्मोहिता विदतया बदमाय याते यच्च प्रजन्त्य अनिमिषां वृषभानुपत्या दूरे यमाक्षुपरिणः स्पृहनीयशीलाः पत्तन्मदः स्वयशसः कथनानुरागः वैक्लव्यपाश्वकलयः बलगैकृताङ्गः तत्ति स्वगुरुपदिकृतं भुवनैकवन्त्यं दिव्यं विचित्रविपुधात्प्रिय विमानशोचिः आबुः पराम मुदमपूर्वम् उपेत्य योगमाया बलेन मुनयस्ततो विकुण्ठं तस्मिन् अदित्यमुनयः षडसज्जमानाः कक्षा समानवयसावत् सप्तमायां देवावशक्षतगृहीतकदौ परात्य केयूरकुण्डलकिरीट विडङ्गवेषौ मत्तत्तिरेव वनमालिकया निवेदौ निन्यस्तयासितं चतुष्टयमाहुमध्ये वक्त्रं भ्रुवाकुडलया स्फुटनिर्गमाप्त्यां रक्ते क्षणेन च मनाक्रवसं तदाणौ वाद्येतयोर् निविविशुर्विशुधुरपृष्ट्वा पूर्वा यरः पुरडवज्रकबाडिकायाः सर्वत्र ये दे अभिशमया मुनयः स्वदृष्ट्या ये सञ्चरन्ति अभिगता अभिषङ्गाः तान् वीक्ष्य वादरसनां चतुरकुमारान् वृत्तान्तसात्तवयसा विदितात्मतत्त्वान् पेत्रेण चात्कललीलाम् अददर्हणां स्तौ तेजो विकस्य भगवत् प्रतिकूलशीलौ ताभ्यां विशत्तस्वनिमिषेषु निशित्यमाणः स्वहत्तमाख्यभिकरेः प्रतिहारपाप्यां ओचे सुहृत्तमतिदृक्षितम् अङ्ग ईषत् कामानुजेन सहसत् उपप्रदाक्षाः मुनरे ऊचुः को वामि हैत्य भगवत्परिचर्ययोश्चैस्तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे कथविग्रहे वां को वा आत्मबद्धयो परिसङ्गनीयः न ह्यन्तरं भगवती समस्तकुक्षाम् आत्मानम् आत्मनि नवो नवसीव धीराः पश्यन्ति यत्र ययोः सुरलिङ्किनो किं व्युत्पादितं ह्युतरवेदि वयं यदो अस्ति तत्त्वाममुष्य परमस्य विकुण्ठवर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्ददीप्यां लोकानितो व्रजमन्तरभावदृष्ट्या पापि यशस्त्रय इमे विभवो अस्ति यत्र तेषामितीरदमुभाववतार्कि घोरं तं ब्रह्मदण्डम् अनिवारणम् अस्त्रभूगैः सत्योहरनुचरा गुरुपिप्यतस्तत् पादग्रहा भवदताम् अधिकादरेण भूयातहोनि भगवद्भिरघारि दण्डो योनो हरेद सुरहेरणमप्यशेषं मा वो अणुदावकलयः भगवत्पदिग्नः मोहो भवेदिह दुनौ प्रथितोरधो अधः एवं तथैव भगवान् अरविन्दनाभः स्वानं विभृत्य सदतिक्रमम् आद्यहत्यः तस्मिन् ययो परमहंस महामुनीनाम् अन्वेषणीय चरणौ चलयन् सहस्रीः
त्वं कथं प्रति हदौ वै एकमस्वपुंभिस्ते अचक्षताक्षकषीयम स्वसमाधिभाव्यं समाधिवाक्यं हंसश्रियोर्वचनयोः शिववायुलोलचिप्राद पत्र शशिकेसर शशिखराम्बुं कृष्णप्रसादसुमुखम स्पृशनीयधाम स्नेहावलोककलया हृदि संस्पृशन्तं श्यामे प्रदा वरसिषोऽभिदया श्रिया स्वचूडामणिं शुभयन्तं युवात्मदृष्ट्यं वेदां सखे प्रतिनितं पिणि विस्फुरन्त्यः काञ्चालिभिर्वरदया वनमालया च कल्पप्रवर्षवलिघ्रम विणदा सुदांसे विन्यस्तहस्तमिदलेन दुनानमब्जं वेक्षक्षुबण्णमहरकुण्डलमण्डनार्थ कण्ठस्तदोन्नसमुखं मणिमत्किरीडं दोदण्डचण्डविपरिः हरदा परात्यहारेण कन्दरघदेन च कौस्तुभेन अत्रोपसृष्टमिति चोस्मिदमिन्तिरायः स्वाणां दिया विरचितं बहुसौष्ठवाद्यं मह्यं भवस्य भवदं च भजन्तमङ्गं निर्मुनिरीक्ष्य न वितृप्तदृशो मुदाघैः तस्यारविन्दनयनस्य पदारविन्दचिञ्चल्कमिश्र तुलसी महरन्तवायुः अन्तर्गतः स्वविवरेण चकार देशं संक्षोभम् अक्षरजुषाम् अविचित्ततन्वोः देव अमुष्य वदनासितपद्मघोषम् उत्प्रेक्ष्य सुन्दरधराधरकुन्तहासं तप्ताशिषः पुनरपेक्ष्य तदीयं हङ्ग्री तन्दं नहारुणमणिश्रयनं निदत्युः पुंसां गतिं मृगयदामिह योगमार्गे ध्यानास्पदं बहुमदं नयनाभिरामं पुंस्तं दर्शयाणम् अनन्यसिद्धैः औत्पत्तिकैः समगृणन् युधमष्टभोगैः कुमारवचो यो अन्धहृदयगतोऽपि दुरात्मनां त्वं स्व अत्यैव नो नयनमूलमनन्तरात्तः यस्यैव कर्णविवरेण गुहां कदो नः पित्राणुवर्णितरः भवदुद्भवेन तं त्वां विदाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरधिं रचयन्तं येषां यत्यानुधावविदिते दृढभक्तियोगनिरुत्कन्तयो हृदि विदुर्मुनयो विरागः आत्यन्तिकं विगणयन्त्यभिदे प्रसादं हिन्वन्यतर्पितभयं गुरुभवुन्नयेस्ते ये अङ्गं तदङ्कृति सरणः भवतः कलायः कीर्तन्यतीर्थयशसः कुशलरसज्ञाः कामं भवस्वरचने निरयेषु नस्ताच्चेदो अलिवत्यदि मुदे पदयो रमेद वासश्च नस्तुलसिवत्यदिदे अङ्घ्रिशोभाः पूर्यदे गुणघनिर्गति कर्णरन्ध्रः पादश्चकत्तयदितं पुरुहूतरोहं तेनेश निवृत्तिम् अवापुरलं दृशो नः तस्मादिदं भगवते नम इत्युदेम ये अनात्मनां धृतयो भगवान् प्रदीतः इति श्रीमद्बाहुदे महापुराणे पारमंस्यां संविधायां तृतीयस्कन्धे जयविजयो सनकादिशावो नाम पंचदशोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोविका जीवनस्मरणं गोविन्द गोविन्द। अथ षोडशोऽध्यायः। ब्रह्मोवाच एतद्गृह्णां तेषां मुनिनां योगधर्मिणां तदनन्त्यजः तेदं वैकुण्ठनिलयो विभुः। श्रीभगवानुवाच वेदोदो पार्षदो वाक्यं जयो वचि एव च अदत्तीकृत्य मां यद्वः बह्वक्रादम् अधिक्रमं यस्तेत योत्कृतो दण्डः भवद्भिर्माम् अनुव्रतैः स एवानुमोदो अस्माभिर्मुनयोः देवहेलनात् तत्त्वः प्रसादयाम्यत्य ब्रह्मदैवं परं हि मे तत्त्यात्मकृतं मन्यः यत् स्वपुंभिरसत्कृताः यन्नामानि च गृह्णादि लोको वृत्ये कृतागसि यो असाधुवादस्तत्कीर्तिं हन्ति त्वचमिवावयः तस्य अमृत अमलयशश्रवणावकाहः सत्यपुनादि जगदास्वपचात् विकुण्ठः सोऽहं भवत्य उपलब्धसुदीर्घकीर्तिश्चिन्त्यां स्वबाहमपि प्रतिकूलवृत्तिं यत्सेवया शरणपत्तपवित्रधेनुं सत्यक्षताखिलमलं प्रतिलप्तशीलं तस्यद्विरक्तमपि मां रुजहादि यस्याः प्रक्षालवार्तयितर्हे नियमान् वहन्ति नाहं तदाप्ति यजमानं हविर्विधानेः चोदत्कृतप्रदमदन् कृतभुङ्मुखेन यद्ब्राह्मणस्य मुखतश्चरतानुघासं दष्टस्य मय्यवहिते द्विजकर्मभागैः येषां विवर्णि अहम् अखण्डविकुण्ठयोगमाया विभूतिर् अमलाङ्घ्रिरज गिरिडिः विप्लं सुकोणविषहेर्यदर्हनाम्बः सत्यपुनादिः सकचन्द्रलामलोहान् ये मे धनुत्विजपरान् दुःखदिर्मण्डीया बुधान् अलप्तशरणानि च वेदबुद्ध्या द्रक्ष्यन्त अघक्षततृशो हकिमन्यवस्तान् सत्तारुषा मम कुशन्त्य अधिदण्डनेतुः ये ब्राह्मणान् मयि दियाः शिवदो अर्चयन्त स्तुष्यत्रदः स्मितसुदैक्षितम् आत्मवक्त्रः पाण्यानुरागकलया आत्मजपत् प्रणन्त सम्बोधयन्त्य अहमिवाहम् उपाहृतस्तैः तन्मे स्वभर्तर अपसायम् अलक्षमाणः युष्मद्व्यतिक्रमगतिं प्रतिपत्य सत्यः भूयोः ममान्तिकमिदं तदनुग्रहो मेः यत्कल्पदाम् अचिरदः प्रतियोर्विभासः। ब्रह्मोवाच अतदस्योसतं देवीं ऋषिकुल्यहं सरस्वतीं आस्वात्यः मञ्जुदष्टानं तेषाम् आत्माप्यादृप्यते सतीं जातयः शृण्वन्तः लक्ष्मीं गुर्वद्गुह्वरां विकाक्षकात् गम्भीरां न विदुस्तच्च चिकीर्षितं
देयोगमायः आरब्धम् आरमेष्ट्यं महोदयं स्वचुः विप्रः प्रहृष्टक्षुद्रत्वचः ऋषिवोचुः न वयं भगवन् विद्मस्तव देव चिकित्सितम् ततः मे अनुग्रहाश्चेदि यदत्यक्ष प्रभाषसे ब्रह्मण्यस्य परं दैवं ब्राह्मणः किल ते प्रभो विप्राणं देवदेवानां भगवान् आत्मदैवतं ततः सदा सनातनो धर्मः रक्ष्यते धनुस्तव धर्मस्य परमो गुह्यो निर्भगारो भवान् मदः तरन्ति ह्यञ्जसा मृत्युं निर्वृत्त यदनुग्रहात् योगिनः स भगवान् किञ्चित् अनुगृह्येत यत्परैः यं वै विभूतिर् उभयाद् अनुवेलमन्विः अर्थादिभिः स्वशिरसा कृतपातरेणुः तन्यार्पिताङ्ग्रीं तुलसी नवदामदाम्नो लोहं मधुव्रतपतेरिव कामयान यस्तं विविक्तं चरितैरनुवर्तमानः नात्यात् परमबाहपदप्रसङ्गः सत्त्वं सुजानुपदं पुण्यरच पुनीत श्रीवत्सलक्ष्मः किमः भगवाजनस्त्वं धर्मस्थिते भगवदस्तुयुः त्रिभिः स्वैः वद्विचराचरमितं त्यजते वदात्तं नूनं व्रतं तदपिता गादि रजस्तमस्य सत्त्वे नुनो वरदया तनुवानिरस्य न त्वं चिदोत्तमफलं यदिहात्मवैभवं कोप्ता पुरुषः स्वर्पणेन ससून्द्रदेन तस्यैव नङ्क्षति शिवस्तव देवपन्था लोह अकर्हिष्यद्वृषभस्य हि तत्प्रमाणं सत्यानभीष्टमिह सत्त्वनिदित्सोः क्षेमं जनाय निजशक्तिभिर्वृत्रुदारेः नैदा पदा त्रैदिपदैर्पदविश्वपत्तुः तेजक्षदमत्वपणतस्य सदे विनोदः यं बाणयो तममदीश भवान् वितत्तेः वृत्तिं नुवा तदनुमन्महि निर्गलेखम् अस्मासवा य उचितो प्रियतां स दण्डो यो अनागसो वयमयंष्महि किल्बिषेण श्रीभगवानुवाच वेदो सुरैतरगतिं प्रतिपत्य सत्यः सम्भ्रम्भ सम्प्रत समाधि अनुपत्तयोगौ भूय सखासमुपदा उभयास्कित आस्योवः शाभो मयैव निमितस्ततवैद विप्राः ब्रह्मोवाच अदे मुनियो दृष्टः नयनानन्तभाजनं वैकुण्ठं तदधिष्ठानं विकुण्ठं च स्वयं प्रभं भगवन्तं परिक्रम्य प्रणिपत्य अनुमान्य च तज्जक्वः प्रमुदितः संसन्त वैष्णवीं श्रियं भगवान् अनुगावाह यादं मा वैष्णवस्तु शं ब्रह्मदेज समर्थ अभिहन्तं नेच्छे मदं तुमे एतत्परैव निर्दिष्टं रमया पुत्रया यदा पराववारिता पारिः वसन्ति मय्युभारदे मयि सम्भ्रमयोगेन निस्त्यज्य ब्रह्महेरणं प्रत्यश्यदम निकाशं मेः कारणल्पि यशा पुनः वास्तावादस्य भगवान् विमानश्रेणिभूषणं सर्वादिशय्या लक्ष्म्यः दुष्टं स्वं दृष्टिमाविशत् दौतः कीर्वाणवृषभौ दुस्तरात् हरिलोकतः अतर्ष्यौ ब्रह्मसावात् अभूदाम विगतस्मयौ ततः विकुण्ठदर्शनात् निवतबाणयोः आहागारमहानस्ति विमानक्रियेषु पुत्रकः तावेव क्षदना दत्तः पार्श्वदप्रवरौ हरेः हृदये जडनिर्विष्टं काश्यपं तेज उल्पणं असुरयोरत्यः तेजसा यमयो हीवः आक्षिप्तं तेज एतः हि भगवंस्तत्विदित्सति यस्वस्यैस्ति तिलयोद्भवहेतुरात्युः योगेश्वरैरपि पुरत्ययं योगमायः क्षेमं वितास्यति सनुः भगवंस्त्रयति तत्रास्पदीय विमृशेन प्रियाणि हार्तः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षोडशो अध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ सप्तदशोऽध्यायः यदुवाच प्रसंयात्मभवा विगीतं कारणं सङ्गयोजितः ततः सर्वैः जवर्तन्त त्रिदिवावे दिवौकसः यतस्तु पत्र आदेशात् अवत्य परिसङ्गिनि पूर्णे वर्षसते सात्वे पुत्रौ प्रसुषुवे यमौ उत्पादः बहवस्तत्र निवेदध्यायमाणयोः दिभिः भुव्यन्तरक्षिच्य लोकस्योरुपयावहः सहाचलाः भुवेश्चेलु दिश सद्वः प्रज्वलुः सौल्काश्चाशनय केदुः केदवश्चार्तिहेतवः भवो वायुः सुदुस्पर्शः बुद्गारान्नीरयन्मुहुः उन्मूलयन्नभवदिन् वात्यानिः वजोत्पजः उत्तसत्तडितम्बोधकटया नष्टवाहने यं नः प्रविष्टमनसा न स्पः व्यापृश्यते पदं चक्रोशगमनः पात्रिरुदन्मिः क्षुभिदोदराः सोदबाणस्य सरितस्य चक्षुमुख शुष्कपङ्कजाः मुहुः परितयो अभुवन् हराः शशिसूर्ययोः निर्गतरथनिह्रातनिविवृत्य प्रजक्तिने अन्धग्रामेषु मुगतः वमन्त्यो अग्निमुल्पणं सुखालोलखडङ्कारैः प्रतिराशिवं शिवाः सङ्गीतवत्प्रोतनवधुन्नमय्य नमय्य शिरोदरां यमुञ्चन् विविधः वाचः ग्रामसिंहं ततस्ततः
करास्ते कर्कशैः क्षत्त कुरैर्नन्तो धरातलं कार्कर रभसा भक्तः पद्यदापन् परुतशः उदन्तो रासतपत्रस्तः नीलादुदपदन् ककाः घोषारण्यच्च पशवः सफलमूत्र मम अहुर्वद गावः अत्र सन् असृक् दोयदाः ऊयवश्रिणः प्रदन् देवलिङ्गानि क्रमः पेदर्विनानिलं ग्रहान् पुण्यदमानन्ये वहनश्चापि दीपितः आदिशैरवक्रगत्यः योजितस्ते परस्परं पुष्पाण्याश्च महोत्पादान् अदत्त तत्त्वविदप्रजाः ब्रह्मपुत्रान्ते बीदः मेढे विश्वसंप्लवं तावादितज्ञौ सहसः व्यज्यमान आत्मपौरुषौ पप्रदादेः आत्मसारेण पायनाप्तिपदी इव विस्पृशो हेम किरीटकोटिभिर्निरुत्तकाष्ठः स्फुरदङ्गदाभुजौ रां कम्पयन्तौ शरणैः पदे पदे अद्यः सुकाञ्चात्कं मदित्यतस्तदुः प्रजापतिर्नामः तयोराकाशत् यप्राख्यस्वदेहात् यमयोर् अजायत तं वै हिरण्यकशिपं विदुः प्रजा यं तं हिरण्याक्षम् असूत साक्रतः चक्रहे हिरण्यकशिपद्व्यम ब्रह्मवरेण च वशहे सबाणां श्लोकं स्त्रीन् अहुदो मृत्युरुत्ततः हिरण्याक्षो अनुजस्तस्य प्रियः प्रीति कृत अन्वहं पदावाणि दिवं यादोः योच्चर्मृहयन् रणं ताम्यक्षसो सख दुत्सहचवं रणकाञ्चननोपरं वैजयन्त्या सजा सृष्टम् असंयस्तम् अहागतं वैजयन्त्या सजा दृष्टम् असंयस्तम् वैजयन्त्या सजा दृष्टम् असंयस्तम् अहागतं मनोवेद्य बलोत्सिक्तं अशून्यम् अहुदोपयं वेदः निलिद्यरिः देवास्ताक्षदाक्षितस्थ विवाहयः सविः तिरोहितान् रश्वः सकमहसा स्वेन तैत्यराट् सेन्द्रान् देवखणान् शिवान् आपश्यन् ज्ञानतत्पुरुषं तत्तनिवृत्तक्रीडिष्यन् गम्भीरं भीमनिस्फुणं यजगाहे महासद्भः वार्तिं पत्त इवत्पिबः तस्मिन् प्रविष्टवर्णस्य सैनिकः यादो गणः सन्नदीय स सात्वसाः अहन्यमाण अवितस्य वर्चसः प्रदर्शितः दूरतरं प्रदुद्रुवुः स वर्षभुगान् उददौ महाबलश्चरन् महोर्मीन् श्वसनेरितान् बहुः मौर्याभिजग्ने तदया विवाहवरीम् आसेदिवांस्तदात् पुरीं प्रचेतसः स वर्षभुगान् उददौ महाबलश्चरन् महोर्मिन् श्वसनेरितान् मुहुः मौर्याभिचक्नेः कथयः विवाहवरीम् आसेदिवांस्तात् पुरीं प्रचेतसः तत्रोपलप्त्यासुरलोकबालकं मासेवितांस्तात् पुरीं प्रचेतसः तत्रोपलप्त्यासुरलोकबालकं यादवगणानां ऋषभं प्रचेतसं स्वयन् प्रलप्तम प्रणिपत्यः नीचवत् जहादते मे यह्याद्राज्य संयुगं तं लोकबालः अधिपतिबृहत्सभाः वीर्यावः तं दुर्मद वीरमानिनां यजित्यः लोके अखिलदैत्यदानवान् यत्राजसूयः पुरा यजत्प्रभो स एवम् उत्सिक्तमदेन विद्विषा दृढं प्रलप्तः भगवान् अपां पदिः रोषं समुत्तं समयन् स्वया धियाः विवोचत् अङ्गोपशमं कदा स्वयं पश्यामि नान्यं पुरुषात् परादनात्मकसं जगहे त्वां रणमार्गगोविदं आरदिष्यत्य असुरशवेः तं मनस्विनोग्यं गृणदे भवात्कृशः तं वीरमारात् अविपत्य विस्मयः सयिष्यसे वीरशयस्पतिर्व्रतः यस्पिताणाम् असतां प्रशान्तिः रूपाणि तत्तिः सदनुग्रहेच्छया यस्तत् विधानम् असतां प्रशान्तिः रूपाणि दत्ते सदनुग्रहेच्छया इति श्रीमद्बाहुली महापुराणे पारमहंस संहितायां तृतीयस्कन्धे हिरण्याक्ष दिग्विजये सप्तदशाध्यायः। श्रीहरे नमः श्रीहरे नमः श्री अद्ब्रह्म गोविगा जीवनस्मरणं गोविन्द गोविन्द। अथ अष्टादशोऽध्यायः। मैत्रीवाच तदेव माहन्य जलेशभाषितं महामनस्तत्विगणयस् दुर्मदः हरेर्विदित्वा कलिमङ्गनार्दात् रसादलं निर्विदिशे त्वरान्वितः ततश्च तत्रापि चिदं धराधरं प्रणीयमाणा अवणिम् अकृतंष्ट्रयां
वष्णस्तमक्षः स्वरुचो अर्णश्रियः जहास जाहो वनकोचरो मृगः आहिणमेह्यक्यमहिं विमुच्य न रसौकसाम विश्वसृजेयम् अर्पिता न स्वस्ति यास्य अनया महीक्षत सुरा अदमा असादितं शोकराकृते त्वं नः सपत्निरभवाय किं प्रदोहो यो मायया अन्त्य असुरान् परोक्षचित्ते तां योगमाया बलम् अल्पपौरुषं संस्थाप्य मूढप्रवृत्ते सुहृच्युतः तयि संस्थितिः द्वारयः शीर्णशेषन् यस्मद् कुजच्युतया ये च दुःख्यं बलिं हरन्ति ऋषभो ये च देवाः स्वयं सर्वे न भविष्यन्त्यमूलाः स दृत्यमाणः हदिदृक्ततोमरेण दंशाप्रहाम मां गाम् उपलक्ष्य वीरां योदं वृषण्यरथात् अम्बुमत्यात् ग्राह हतः सकरेणु यदेभ्यः तं नित्सरन्त सलिलात् अणुत्रुतः हिरण्यकेशो स्थिरदं यदा जशः सरादंष्ट अशनि निस्पणः अप्रवित् गतः क्रियाम किं वसतां विगर्हितं सगाम् उतस्तात् सलिलस्य गोचरे विन्यस्य दस्याम अददात् स्वसत्त्वम् आविष्टुतः विश्वसुचा प्रसूनः आबुध्यमानः विबुधिः पश्यतु हरेः हरणशक्तं रमणीयो उपकल्पं महाकदं काञ्चन चित्रदंशं कर्माणि अवीक्षं तदन्तं दरुक्तः प्रचण्डमन्युः प्रहसंस्तं बभाषे श्रीभगवानुवाच सत्यं वयम्बो अणकोचरा मृगः युष्मत् विधान् मृगयेः ग्रामसिंहान् न मृत्युभाषः प्रतिमुक्तस्य वीरः विगत्कनं तव गृह्णन्त्यपत्र एरे वयं न्यासहरा द्रसोगसां पदक्रिया कपियात्रिद्रात्रिवात् प्राविदास्ते दष्टमहे अदाभिः कथञ्चिदाजौ स्तेयं क्वयामः परिणोत्पात्य वैरं त्वं भद्रताणां किलः व्यूतवादिभो अटस्पनो अश्वस्तया अश्वणुः संस्थाप्य चारयन् ब्रह्मचार्यो स्वकानां यस्वां प्रतिज्ञां नादिविपत्य रिवाच स्व अधिष्ठित भगवतः प्रलब्धस्य ऋषाप्रशम् आजहारोल्पणं क्रोधं अहिराडिव सृजन् अमर्षितः स्वसान् मन्य प्रचलितेन्द्रियः आसत्यतरसा दैत्योः कदयाभ्यहणत् हरिं भगवस्तु तदा वेगं यथष्टं रिपुणोरसि अवञ्च्यत्य तिरश्चेनुः योगारूढ इवान्तकं पुनर्गतं स्वमातायः प्रामयन्तम् अभिक्षसः अप्यतावत् हरिः कृतः सम्भ्रम्भ दर्शतच्छतम् अतश्चः कदयाराधिमे दक्षिणस्यां भ्रुवि प्रभुः आजक्ते सदु गोदां सौम्यः कदयः गोविद अहणत् एवं गदाप्यं गुर्वेभ्यां हर्यक्ष हरिरेव च जिगीषयः सुसंरप्तान् अन्योन्यम् अभिचक्नदुः तयोस्फुरस्य दिक्पकदाहदाङ्कयोः शतस्रवक्त्राणं प्रवृत्तमन्यवोः विचित्रमार्गे शरदोर्जिगीषया व्यापादिलायामिव शुष्मिणोर्मृदः दैत्यस्य दैत्यावयवस्य मायाः गृहीतबालाः गणोर्महात्मनः पौरव्यमह्यं त्रिषदुर्विमर्तनं चतुर्क्षुराहात् त्रिशिभिर्वृतस्वराट् आसन्नसौन्दर्यम् अभेदसात्वसं कृतप्रतीकारं महाद्यविक्रमं विलक्षदैत्यं भगवान् सहस्रने जहाद नारायणम् आदिसूकरं ब्रह्मोवाच एष ते देवानाम् अङ्घ्रिमूलम् उभयेषाम् विप्राणां सौरभेयीनां भूतानाम् अप्यनागसाम् आगुष्कृत् वयकृत् दुष्कृत् अस्मत् रात् अवरो असुरः अन्वेषन् अप्रतिरदो लोकानडति लोकण्डकः पैन मायाविनं सत्तं निरङ्कुशम् असत्तमम् आक्रीड बालवद्देवः यदा आसी विषमुत्तिविदं न यावदेष वर्तेदः स्वां वेलां प्राप्य दारुणः स्वां देवः मायाम् आस्तायः तावत् जक्ष्युगमच्युत एषा घोरतमा सन्त्यालोह च चम्बत्करी प्रभो उपसर्पति सर्वात्मन स्वराणम जयमावह अदनैषः अभिचिन्नाम योगो मौहृत्तिको ह्यगात् शिवाय नस्तं सुहृदामाशु निस्तर दुस्तरं दृष्ट्या त्वां विहितं मृत्युमयम् आसादित स्वयं विक्रम जैनं मृदे हत्वः लोहानादेः शर्मणि इति श्रीमद्बाहुले महापुराणे पार्वंश संविधायं तृतीयस्कन्धे हिरण्याक्षवदे अष्टादशो अध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द। अदे एकोनविंशत्यः मैत्रिवाच अवतार्यमदिं तस्या निर्गलिकामृतं वशः प्रहस्य प्रेमगर्पेण तत् अवाङ्गेन स्वाक्रहीत् तदत्सवत्तं मुखतश्चरन्तम् अहुतोपयं जगणोत्पत्ति कदयः हनावासुरमक्षजः सा हता तेन कदया विहता भगवत्करात् विघुन्निता अवदत्रे च
तदत्पुदम् इवाभवत् स ततः लप्यते यत् अभिनववादे निरायुधं वाणयन् समृद्धे धर्मं विश्वक्सेनं प्रकोपयन् पदायाम् अविवित्तायां हाहाकारे विनिर्गते आनयामास तद्धर्मं सनापं चास्मरत्विभुः तं चक्रचक्रं त्रिपुत्र अदमेन स्वपार्षदमुख्येन विसज्यमानं चित्रः वाचः अदत्पिदं के शरणं तत्रस्मासन् स्वस्ति ते अमुम जहीति सदं निशाम्यात् तदङ्गमकृतो व्यवस्थितं पद्मपलाशतोषणं विलोक्यः चामर्ष परिप्लुतेन्द्रियः पुरुषः स्वदन्तच्छदं छन्दं सन्दच्छदं मादसस्वसन् करदंशश्चक्षुर्भ्यां पञ्चक्षाणो दहन्निव अभिप्रत्य स्वपतयः अदो आसीत्य आहणधरिं पदसव्येन तां साधुः भगवान् यज्ञसुग्रः लीलयामिषतः प्राहरत् बादरं हसम् आह चायुधम् आदत्स्व अटस्वत्वं जिगीर्षसि स तदा भूयस ताडयन् गणदत्पुरुषं तां स आपदतिमवीक्ष्य भगवान् समवस्थितः चक्रः लीलया प्राप्तं गरुत्पाणिव पण्डिकिं स्वपौरुषे प्रतिहते हदमानो महासुरः नैचर्गदाम दीयमानः हरिणः विगतप्रभः चक्रः जिगितं चक्रः त्रिशिखं सुलभं ज्वलनलोलुपं यज्ञाय त्रुतरूपाय विप्राय अविचरन् यथा पदोचसातैत्य महापडात्पिदमन् सकासतन्तः क उदीर्णदीदिति चक्रेण चिच्चेत निषादनियमिनः हरिर्गतः ताक्षपतत्रमुर्जितं कृत्ने सुशूलेः बहुधारिणा हरिः प्रत्यत्य विस्तीर्णमुरो विभूतिमत् प्रवृत्तरोषत्स घडोरमुष्टिना नधन् प्रहृत्यान्तर्दीयतासुरः तेन तमाहरः शत्र भगवान् आदिसूगरः नागं वद मणक्पावे सृजा अदे इवत्विवः अधुरुदा असृजन् मायां योगमायेश्वरे हरव यां विलोक्यः प्रजास्त्रस्तः मेणिः अश्वभसंयमं प्रभुर्वायवश्चण्डास्तम पांसवमैरयन् इत्यहो निवेदरावणः क्षेपणिः प्रहिता इवः यो नष्टवाहनप्रौगैः सविद्युत् स्तनयुत्तभिः पश्यद्भिः पूयकेशास्कृत्य विन्मूत्रास्तीनि शासकृत्य त्रयः प्रतिदृश्यन्तः नानायुधमुचो अनघ दिक्वाससो यातान्यः शूलिन्यः मुक्तमोत्तजाः बहुभिर्यक्षरक्षांसि पद्यस्फरतकुञ्चरैः आददायभिरुत्सृष्टः हिंसः वाचो अधिवैशसाः तादृशपदानां मायानाम् आसुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुङ्क्त तैदं त्रिपात् तदा तिदेः समभवत् सहसा प्रतिवेपतुः स्मरन्त्यः पत्र आदेश तना चासुक् प्रशुश्रुवे विनश्चासस्पमायासु भूयश्चाव्रज्य केशवं वृषभगुहमाणो अमुं तदृशे अवस्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तं वज्रसारिरलोक्षजः खरेण कर्णमूले अहन् यदा त्वाष्ट्रं मरुद्वदिः स आहुतो विश्वजिता शवज्ञः परिभ्रमत्कात्र उतस्थलोचनः विषन्नमहङ्ग्रि शिरोरुहो अवदत् यदा नहेन्द्रो लुलितो नमस्पदा शिदौ शयनः तमकुण्डवर्चसं करादंशं परितष्टदच्छदम् अचादियो वीक्षः सशंसराघदा अहो इमं को नु लभेद संस्थितिं यं योगिनो योगसमाधिना रहोत्यागन्ति लिङ्गात् असदो मुमुक्षया तस्यैष तैत्यऋषभः पदा हदो मुखं प्रपश्यंस धनुमुत्ससज्जः वेदोतो पार्श्वतापस्त्यः सावत्यादाव सद्गतिं पुनः कतिपयैः स्थानं प्रपत्स्यते जन्मभिः देववचुः सावत्यादौ असद्गतिं पुनः कतिपयैः स्थानं प्रपत्स्यते जन्मभिः देववचुः नमो नमस्ते अखिलयज्ञतन्तवे स्थितौ गृहीतामलव सत्त्वमूर्तये यश्च हदो अयं जगताम् अरुन्धुतस्तत्पादभक्त्या वयमीश निर्वृताः यद्वाच एवं हिरण्याक्षम् असह्य विक्रमं स साधयित्वा हरितादिसूकरः जहामलोकं स्वमखण्डितोत्सवं समीडितः पुष्करविष्टरादिभिः मया यदानोक्तमम् अवादि दे हरेः कदा भृतावतारस्य सुमित्रचेष्टितं यथा हिरण्याक्ष उदारविक्रमो महामृदे क्रीडनमन्निराकृतः सुदुवाच इति कौशलवाक्यादाम् आश्रित्य भगवत्कथां श्रद्धानन्तं परं लेभे महाबाहवदत्कुज अन्येष पुण्यश्लोकानाम् उत्तम यशसां सदाम् अवश्रुत्य भवेन्मोदः श्रीवत्साङ्गस्य किं पुनः यो गजन्तं चषग्रस्तं ध्यायन्तं चरणाम्बुजं शोषन्तीनं करेण्यं पृच्छदो अमोचयत्कृतं तं सुकरात्यं ऋजुभिः अनन्यशरणेन्द्रभिः हृदश्चः कोणसेवेद दुरारात्यम् असाधुभिः यो वै हिरण्याक्षवरं महात्मतं विक्रीडितं कारणसुकरात् पुनः शृणोति गायति अनुमोदति अञ्जसा विमुच्यते ब्रह्मपदादभित्कुजाः
एतन् महापुण्यामलं पवित्रं धन्यं यशस्यं फलमायुराशिषां प्राणेन्द्रियाणां युधि शौर्यवर्तनं नारायणो अन्ते गजरङ्गसन्वतां श्री श्रीमद्बाहुले महापुराणे पारमहंस्यां संहितायां तृतीय स्कन्धे हिरण्याक्षवधो नाम एकोनविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। ओं वराहाय नमः। नारायण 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 नारायण। आदिविंशोऽध्यायः। शृणुवाच महिं प्रतिष्ठमत्यस्य सौदे स्वयंभुवो मनुः कान्यं प्रतिष्ठन्ते द्वाराणि मार्गाय अवरजन्मनाम सप्तः महाबाहुः कृष्णस्यैकान्तिकसुहृत् तत्याचारक्रजं यस्तत्याचाक्रजं कृष्णः सावत्यम् अघवानिविधि वैवायणात् अणवरो अहिते तस्थितेहजः सर्वात्मनः कृष्णं तत्पारांश्चाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयम् निर्जस्थितसेवया अपगम्य कुसावर्त आसीनं तत्त्ववित्तमं तयोः संवदतुः सूतः प्रवृत्तः क्षमणकथाः पापगङ्गः हरेः पादाम्बुजाश्रयः ताणः कीर्तयन् वर्तन्ते कीर्तन्य उदारकर्मणः असक्तकोणदप्यधालीलामृतं पिबन् एवमुग्रसभः कृष्णः ऋषिभिर्नैमिषायनैः भगवत्ये अर्पितात्यात्मस्थानाः श्रूयतामिति सुदुवाच हरेर्दृढघोडधनोः स्वमायः निसंयः वोरुत्तरणं रसातलमत् लीलां हिरण्याक्षम् आवज्ञया हदं सञ्जातः मणिमाः भारतः। राम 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 राम। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अदैकोविंशो अध्यायः। पितृवाच स्वयंभुवस्थित्य मनुर्वंशः परमसम्पदः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अदविंशोऽध्यायः। शृणुवाच महिं प्रतिष्ठम् अत्यस्य सौदे स्वयंभुवो मनुः कान्यन् वरिष्ठत् द्वाराणि मार्गाय अवरजन्मनां सत्ता महाबाहोद कृष्णस्यैकान्तिकसुहृत् यासित् अजा यस्तत्याजाकृजं विष्णुः सावत्यम् अघवानिति वैवायण अणवरो महित् तस्य देहजः सर्वात्मना शतकृष्णः तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन् मैत्रेयं विरजास्तीर्थसेवया अवगम्य कुशावर्त आसीनं तत्त्ववित्तमं तयोः संवदतौ सूदः प्रवृत्तः क्षमणा कथाः आपगङ्गः इवाग्निर्हरे पादाम्बुजाश्रयः ताणः कीर्तय वर्तन्ते कीर्तन्युदारकर्मणः प्रसक्तकोणतप्यदः हरिलीलामृतं पिबन् एवमुग्रसभा पृष्टः ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मस्थानाः श्रूयतामिति सुदुवाच हरेर्धृतकोणधनो स्वमायः निसंज्ञ घोरोत्तरणं रसातलात् लीलां हिरण्याक्षम् अवज्ञया हदं सञ्जातहर्षो मुनिमाः भारतः। पितृवाच प्रजापतिपदे षष्ठः प्रजासत्य प्रजापतिन् किम् आरभते ते ब्रह्मन् प्रकृह्यव्यक्त मार्गवित् प्रबृह्यव्यक्त मार्गवित् ये मरीच्यादियो विप्रायस्तः स्वयंभुवो मनुः देवै ब्रह्मणः आदेशात् कथमेतत् अभावयन् सत्प्रियः किम् असृजत् सदन्द्र उदकर्मसु आहुस्वित् संहता सर्व इदं स्म समकल्पयन् यद्वाच दैवेन दुर्बतर्केण परेण अनिमिषेण च जातक्षोभात् भगवतः महान् आसीत् गुणत्रयात् अजप्रधानं महतस्त्रीलिङ्गो दैवचोदितात् जातससर्ज बोधादित् वेदादीनि पञ्चशः तानि चैकिकशः द्रष्टुम् असमर्थानि बौद्धिकं संहत्य दैवयोगेन हैममण्डम् अवासृजन् सो अशिष्टाति सरले आण्डकोशो निरत्मकः साक्रम्ये वर्षसहस्रम् अन्ववात्स्यत् तमीश्वरः अस्या नाभिरभूत् पद्मं सहस्रात्कोरुदीदिति सर्वजीवनिघायैको यत्र स्वयम् अभूत् स्वराट् स्व अनिविष्टो भगवता यश्चेदेः सरलाशये लोकसंस्थं यदा पूर्वं निर्ममे संस्थया स्वया
असज्जाचार्या अविद्यां पञ्चपर्वणमक्रतः तामिसम् अन्धतामिसं तमो मोहो महातमः रससज्जात् मनकायः नाभिनन्तं तमोमयं चक्रहुर्यक्षरक्षांसि रात्रिं क्षुत्रसमुद्भवां क्षुत्रभ्याम् उपसृष्टास्ते तम जक्तुम् अभिदुत्रुः मा रक्षतेनं जक्षत्वम् इत्यूचुः क्षुत्रदात्युदः देवस्थानः संयुक्त मामं चक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजाभूयोऽयं बहुविधः देवता प्रभयाय दिव्यन् प्रमुखदो असृजत् शत्रुभ्याम् उपसृष्टास्ते तं जक्तुम् अभिदुत्रुः मा रक्षतेनं चक्षत्वम् इत्यूचुः क्षुत्रदात्युदः देवस्थानः संयुक्त मामं चक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बहुविध देवताः प्रभयाय दिव्यन् प्रमुखदो असृजत् दे आहसु देवयन्तो सृष्टां तां प्रभामहः देव अदेवान् जगणतः सुजतिः स्मादिलोलुपान् येनं लोलुपतयः मैदनाय अभिपेदिरे ततो असंस भगवान् असुरैः निरपत्रवैः अन्वीयमानस्तमस्तरसा तत्त्वभेदः प्रलापदत् स्व उपप्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूप आत्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणेन असुजं प्रजाः ता इमाय विदं उपाक्रामन्ति मां प्रभो त्वमेष किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेष क्लेशदस्तेषाम् अनासन्नवदां दव सो अवदार्यस्त्यः कार्पण्यं विविक्तात्यात्मदर्शनः विमुञ्चात्मतनुं घोराम् इत्युक्तः विमुमोचः तां प्रणच्चरणाम्बोजां पदविह्वललोचनां काञ्जीकलापविलसत् दुहूलच्छन्नरोदसम् अन्योन्यश्लेषयोत्तुङ्गं निरन्तरं वयोदरां सुनासां सत्पिचां स्निग्धा हासलीला अवलोकनाम् ऊहन्ति मृडया आत्मानं नीलालः वरुदिनीम् उपलप्त्यासरा धर्मे सर्वेः सममुः स्त्रियम् अहो रूपम् अहो दैर्यम् अहो अस्त्यनभं वयः अद्य कामयमाणानाम् अहमेव विदर्भति विदर्पयन्तो बहुधा तां सन्त्यां प्रमदा हृदिम् अभिसम्भाव्य विश्रम्भात् पद्यपृच्छन् कुमेधसः पासि कस्यासि रम्भोर् को वार्तस्ते अत्र भामिनी रूपत्रविणपन्येन दुर्भगान्नो विवादसे यावः काशित्वम् अबलदृष्ट्यः सन्दर्शनं दव उत्सुनोक्षीक्षमाणानां कन्दुकक्रीडया मुनः नैककृते जगतिः शालिनी पादपत्वं नन्त्यामुः करतलेन ततत्पदङ्गं मत्यं विशीततिः बृहत् स्तनभारपीतं शान्ते दृष्टिरमला सुशिकासमूहः इति सायन्तनीं सन्त्याम् असुराः प्रमदा यदिं प्रलोभयन्तं जक्रुः मत्वा गूढधियस्त्रियं रहस्य भावगम्भीरं चक्रन्ति आत्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्व अप्सरसं गणान् विसर्ज्य धनं त्वां द्वै ज्योत्स्नां कान्तिमतीं प्रियां स एव झादुः प्रीत्यः विश्ववसु पुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवान् आत्मतन्त्रिणा दिक्पाशुषु मुक्तकेशान् प्रेक्षः चामीलयत् तृशौ चक्रुस्तत्विसृष्टां दां जृम्भणाख्यां तनुं प्रभोः चित्राम् इन्द्रिय विक्लेदो यया भूतेषु दृश्यते येनोच्छिष्टान् दर्शयन्ति अमुन्मादं प्रचक्षते ऊर्जस्वन्तं मन्यमान् आत्मानं भगवानजः सात्यन् गणान् पितृगणान् परोक्षेण असृजत् प्रभुः स आत्मसत्त्वं तं कायं पितरः प्रतिपेतिरे सात्युत्यश्च पितृभ्यश्च कवयो यद्विदन्वदे सिद्धान् विद्याधरांश्चैव तिरोधानेन स्व असृजत् वेद्यो अददत् तमात्मानम् अन्तर्धानाख्यम् अद्भुतं स किन्नरान् किंपुरुषान् प्रत्यात्म्येन असृजत् प्रभुः वाणयन् आत्मना आत्मानम् आत्माभासं विलोकयन् यद् तज्जक्रुः रूपं त्यक्तं यत्परमेष्टिना यदि भूय गायन्तस् तमेवोषसि कर्मभिः देहेन वै भोगवदा सयानुः बहुचिन्तया सर्गे अनुपचिते क्रोधात् उत्ससर्जः तत्प्रभुः ये अहियन्ताम् उदकेश अहयस्ते अङ्गजक्तिरे सर्वः प्रसद्पदक्रोधा नाह भोगोरुकर्माणि
कंदराः स आत्मानमन्यमानः कृतकृत्यं विवात्मभूः तदा मनुन् ससज्जान्ते मनसा लोहभावनान् दैत्यः स अत्यसृजत्स्तेयं परम परमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टः प्रशंसुः प्रजापतिम् अहो एतज्जगत्सृष्टः सुकृतं वद मे वददे कृतं प्रतिष्ठितः क्रिया यस्मिन् साहमन्नं मदामहे। तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषिकेशः ससज्जाभिमदा प्रजाः देव्यश्चैकिकशः स्वस्तिः देहस्यांशमदाब्जः यत्तत् समाधियोगत्ति तवो विद्या विरक्तिमत्ते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विंशोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविंद गोविंद अधिकविंशोऽध्यायः। तद्वाच स्वयम् उवस्थ्य वै मनोर्वंशः परमसम्पदः कथ्यतां भगवन् यत्र मैदने नैतिरे प्रजाः प्रियवृदत्ताणपादौ सुधः स्वयम् उवस्थ्य वै यदा धर्मं जगुपतुः शब्दत्तीव वदिं महिं तस्य वै दुःखितः ब्रह्मन् देवहूतीति विश्रुता तत्ते प्रजापतेरुक्ता कर्तमस्ति त्वयानघ तस्यां स वै महायोगी युक्तायं योगलक्षणैः ससज्जगदिता बीर्यं तन्मे शुश्रूषवे गत वसेद्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणसुतः यदा ससज्ज बोधानि लब्ध्वा बाल्यां च माणवीं यद्विवाच प्रजा सृजयति भगवान् कर्तम ब्रह्मणोदितः सरस्वत्यं तपस्तेवे सहस्राणां समादश पदसमाधियुक्तेन क्रियायोगेन कर्तमः सम्प्रवेदि हरिं भक्त्यः प्रपन्नवरदाशुषं तावत् प्रसन्न भगवान् पुष्कराक्षप्रदेयुगे दर्शयामास तं शब्दः शाब्दं ब्रह्म ततत्प्रभुः ततं विरचमग्गावं सिदद्वत्परस्रजं सिक्तनीलालभभ्राद प्रप्राप्त्यं दीर्घ अम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं स्वेदद्बलक्रीडनकं मनस्पर्शस्पिदेक्षणं विन्यस्तचरणाम्बोजम् अंशदेशे गरुत्मदः दृष्ट्वाके अवस्थितं वक्षश्रियं कौस्तुभकन्दरं व्याधहर्ष अवदन्मोत्ना क्षितौ तप्तमणोदः कीर्भिस्त्वप्य प्रणात् प्रेरिति स्वभावात्मप्रदाञ्जलिः। ऋषिर्वाच जुष्टं पदात्यागिल सत्त्वराशेः सांसित्यमक्ष्णस्तपदर्शनान्नः यद्दर्शनं तन्मभिरीड्य सद्य आशासते योगिनो रूढयोगाः ये मायादे हलमेतसस्तत् पादारविन्तं भवसन्तु बोधम् उपासते कामलवाय देशं राशिष कामग्निनिरये अवियस्युः तदा स चाहं परिवोढकामः समानशीलां गृहमेतदेनुम् उभेयवान् मूलम् अशेषं मूलं दुराशय कामदुःखं घृपस्य प्रजापतस्ते वचसा तीसतन्त्या लोह किलायं कामखलु अनुबत्तः अहं च लोहान् अनुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोहं च लोहान् कदान् पशुंश्च हित्वा श्रितास्ते चरणादपत्रं परस्परं तत्पुनभातशीत पीयूषनिर्गापितदेहधर्माः नदे अजराक्षभ्रमिरायुलेषं वयोदशारं त्रिशतं षष्टिपद्म षण्यप्यनन्दश्चति यत्रिणाभिः करालस्रोधः जगताश्चित्य तावत् एकः स्वयं सञ्चरः चतुर्क्षयः स्थितीयः आत्मनि अधियोपमायुय प्रजस्यदपासि पुनर्गसिष्यसि यदोर्नाभिर्भगवन् स्वशक्तिभिः एतत्पदादेशपदं तवेप्सितं यन्मायेन स्तनुषे बोधसत्त्वम् अनुग्रहायस्त्वभि यर्हिमाय्य रसत्तुलस्य धनवा विलक्षतः तं ताणुबुद्ध्योपरतक्रियार्थं स्वमायः वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपादसरोजमल्पीयसि कामवर्षम्। ऋषिवाच इत्यब्जलीकं प्रणुतो अब्जनाभस्तमापपाशे वचसां हृदेन सुवर्णवक्षोपरि रोचमानः प्रेमस्मिततीक्षण विभ्रमद्ब्रूः। श्रीभगवानुवाच विदित्वा तव चैत्यं मे परैव समयोजितत् यदर्थम् आत्मनियमैस्त्वयैवाहं समर्चितः अवे जातुं ऋषैव स्यात् प्रजात्यक्षमातर्पणं भवेत् विदेशतितराम मयि सङ्कल्पितात्मनां प्रजापतिसुतसम्रान् मनोविख्यातमङ्गलः ब्रह्मावर्तन्यो आदिवसन् शास्त्रे शब्दार्णवां महिं सचेह विप्र राजर्षि महिष्य हतरूपया आयास्यते तदुक्षास्त्वां परश्वधर्मकोपितः आत्मजामसिदा भाङ्ग्यं मयोशीलगुणान्विदां गृह्यन्तीं पदिं दास्यति अनुरूपाय ते प्रभु समाहितं ते हृदयं यत्प्रेमान् परिवत्सरान् सात्वं ब्रह्मन् जुगवधूः काममाशु भजिष्यति याद आत्मबुधं वीर्यं नवदः प्रसविष्यति वीर्यं तदीय ऋषयः आदास्यन्ति अञ्जसा आत्मनः पञ्चः सम्यक् अनुष्ठाय निदेशं न उसत्तमः मयि दीर्घकृताशेषः क्रियात्वं मां प्रवक्ष्यसे तत्पादयां च जीवेषु तत्त्वा चाभिम् आत्मवान् मयि आत्मानं सह जगत् रक्ष्यस्य आत्मनि चाभिमां सहाहं स्वांशकलया तद्वीर्येण महामुने तव क्षेत्रहेतु एव हृद्यां प्रणेष्ये तत्त्वसंविदां
इत्येवाच एवं तमिळुभाष्यात् भगवान् प्रत्यगक्षजः जहामबिन्दुसरसः सरस्वत्य परिषदात् निरीक्षितस्तस्य ययावशेषचित्तेश्वरा विश्रुतचित्तमार्गः आकर्णीयं तत्र अदेन्द्रपक्षे उच्चारितं स्तोममिति उदीर्णसामे अधसम्प्रस्थितेः रसुक्ले कर्तम भगवान् ऋषिः आस्ते स्पः बिन्दुसरस्य तं कालं प्रतिपालयन् मनुस्यन्दलमास्ताय साधुहोमपरिच्छदम् अवलोक्य स्वां दुहितरं सपाद्य पर्यटन् महिम् अस्मिन् सुतन्वन् अहनि भगवान् यत् समादिशत् उपायात् आश्रमपदं मुनेः शान्तव्रतस्य तत् यस्मिन् भगवतः नेत्राण्यवदन् अश्रुचिन्तकः कवया सम्परीतस्य प्रपन्य अर्पतया वृषं तत्ते बिन्दुसरो नाम सारस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिकणसेवितं पुण्यत्रिमलदाचार्यैः पूजत् पुण्यमृगत्पजैः सर्वत्र फलपुष्पाट्यं वनराजे श्रियान्वितं मत्तच्युत गणैर्कुष्टम मत्त प्रमरविक्रमं मत्त भक्तिनडाडोपम् आह्वयन्तम् आह्वयन् मत्तगोकिलं कदम्बचम्पकाशोककरञ्च बहुलासनैः कुन्दमन्दारगुडजै चूदपोदे अलङ्कृतं आरण्डवैः प्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारस्य चक्रवाकश्च चकोरैर्वल्गूजितं तदैव हरिणैः क्रोडैः स्वाभिर्ते कवयकुञ्जरैः गोबुच्चैः हरिभिर्मर्गैर्नकुले नाभिर्वृतं प्रविश्य तत्यत् परमादिराजसहात्मजः तदर्थ मुनिमासीनं तस्मिन् हुदाशनं विद्योतमानं बभुषा दवस्युचिरम् आदिक्षामं भगवतः स्निग्धाभाङ्गावलोकनात् तत् व्याहृत अमृतकला पीयूष श्रवणेन च प्रांशं पद्मकलासाक्षं जडिलं चिरवाससं अवसंसृत्य मरणं यथार्थम् असंस्कृतम् अधोर्जम् उपायादं श्रुतेवं प्रणदं पुरः सपद्यः पद्यकृष्णात् प्रतिनन्त्य अनुरूपया गृहीतार्पणमासिनं संयतं प्रणयन्मुनिः स्मरन् भगवता देशम् एत्यः स्लक्ष्णया गिरा नूनं चङ्क्रमणं देव सदाम संरक्षणाय दे पदाय च सदं यस्तुं हरिः शक्तिः पालिनी यो अत्यन्तवायुनं यमधर्मप्रचेतसां योबाणिस्थान आदत्से तस्मै शुक्लाय दे नमः न यदा रथमास्ताय चैत्रं मणिगणार्पितं पुष्पोज चण्डकोदण्डो तदेन त्रास्यन् स्वसैन्य शरणक्षुण्णं व्यवयन्मण्डलं भुवः विकर्षन् प्रहदीं सेनां पर्यटन् अंशुमानिव तथैव सेदवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचितां राजन् विद्यरण्यबलदस्युभिः आधर्मस्य समेदेः लोलभिर्जङ्गुषैर्नृभिः शयाने त्रयलोहो अयं नस्युप्रस्तो विनङ्क्षति अदापि पृच्छत्वां वीरपयदत्तं त्वमिहागतः तत्त्वयं निर्दलीखेनः प्रतिपत्यामहे हृदा श्रीमद्भागवते महापुराणे पारमहंस्यां संविधाने तृतीयस्कन्धे एकाविंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ द्वाविंशोऽध्यायः ऐतरेवाच एवम् आविष्कृताशेष गुणकर्मोदयो मुनिं सवृडे वदन् सम्राट् उपारदम् उवाचः अनुवाच ब्रह्मा सृजत् स्वमुखतो पुष्पान् आत्मपरिचयां छन्दमयस्तवो विद्या योगयुक्तान् अलम्बडान् तत्प्राणया सृजत् चास्पन्तो सहस्रात् सहस्रपात् हृदयन्दस्ति हि ब्रह्म शत्रुभङ्गं प्रचक्षते अधो ह्यन्योन्यमात्मानः ब्रह्मशत्रं च रक्षति स्वाव्ययो देवः स यः सदात्मकः तव सन्दर्शनादेवश्चिन्ना मे सर्वसंशयः यस्त्वयं भगवान् प्रीत्यः धर्ममाहदिरक्षिषोः दृष्ट्या मे भगवान् दृष्टः तद्दर्शो यो अकृतात्मनां दृष्ट्या पादरजस्पृष्टं शिष्टां मे भगवतः शिवं दृष्ट्या त्वया सृष्ट अहं कृतश्च अनुग्रहो महान् अभाप्रतैः कर्णरन्ध्रे दुष्टा दृष्ट्योऽसदीर्ग्रह स भगवान् दुहितृस्नेहं परिकृष्टात्मनो मम शोधमस्कस्यति नस्य श्रावितं कृपया मुने देवदत्तानपातस्वसेयं दुहिता मम अन्विच्छति फलिं युक्तम् अयशीलगुणादिभिः यदा तु बौद्धः शीलश्रुतरूपवयो गुणान् अशृणनारदादेशः त्वय्यासीत् कृतनिश्चया तत्प्रदिश्यत् च प्रियमं शत्रुयोपहृदां मया सर्वात्मनानुरूपं ते गृहवेदिषु कर्मसु उच्यतस्य हि कामस्य प्रतिवादो न शक्यते अभिनिर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उच्यतम् अनाथृत्यः कीनाशम् अभियाचते क्षीयते तच्च सप्तस्वेदं मानश्चावज्ञया हतः अहं त्वाश्रणवं व्युत्पन्नं विवाहार्थं समत्यदम् अधस्तु उपकुर्वाणः प्रत्ताप्रतिगृहाण मे ऋषिर्वाच बाणमुद्बोधकामो अहमप्रत्त च दवाक्पद्या आवयोरनुरूपो असु आद्यो वैवाहिको विधिः कामस भूया नरदेव दे अस्याः पुत्र्यः समाम्नाय विधौ प्रदितः क एव दे तनयां नात्र्येदः स्वयैव कान्त्यः शुभदिं विव श्रियं यं हर्यवृष्टिः प्रणदङ्कृति शोभां
विक्रीडितं कन्दुकविक्फलाक्षिं यस्वा वसन्यपदन्त् स्वात् विमानात् विलोक्य सम्मोहं विमूढचेताः तां प्राप्यन्तीं ललना ललामहम् असेविदश्रीचरणैः अदृष्टां वत्सां मनोरुच्यपतः स्वसारं को तानुमन्येत बुधो अभियादाम् अधोपजिष्ये समयेन साध्यहं यावत् तेजः पृथ्व्यादात्मनो मे अधो धर्मान् पार्मांस्यमुख्यान् शुक्लप्राप्तान् बहुमन्ये अभिहिंसान् यदो अभवत् विश्वमिदं विचित्रं संस्थास्यति यत्र च भावतिष्ठते प्रजापदिनं फलिते बदिरेश मह्यं परं प्रमाणं भगवानन्तः मैत्रेयवाच स उक्तधन्वन् नियदेवावभाषे आसिच्य दृष्टिम् अरविन्दनाभं दियवकृष्णन् श्रुतसोपितेन मुखेन चेतुर्लुपेदेवहूत्याः स अनत्यात्मव्यवसितं महिष्यः दुहितस्फुटं तस्मै गुणकणाट्याय तदो तुल्यं प्रहर्षितः शत्रुपा महाराज्ञः पारिबत्तान् महाधनान् सम्पत्तिः पद्यतात् प्रीत्यः भूषावासपरिच्छदान् तत्तां विहितरं सम्राट्य शत्रुक्षाय गदव्यतः अवगस्त्यश्च बाहुत्यम् औत्कण्ड्य उन्मदिदाशयः अशक्तमं सत्विरहं मुञ्चन् पार्श्वकलां मुहुः आसिज्यद् अम्बवत्से वत्स आसिज्यद् अम्बवत्सेदि नेत्रोदयेन दुहितुक्षिकाः आमन्त्रितं मुनिवरम् अनुज्ञातमसहानुगः ततस्ते रथमारुह्य सभाग्य स्वपुरं तुभः उभयो ऋषिकुल्यायः सरस्वत्या असुरोदसोः ऋषीणाम् उपशान्तानां पश्यन् आसमं संवदः समायान्तम् अभिप्रेत्यः ब्रह्मावर्ता कृत्या प्रदीं गीतसंस्कृतिवादित्रैः प्रत्युदीयुः प्रहर्षिताः पश्चिस्पति नाम पुरिः सर्वसम्पत्समन्विता न्यवदन् यत्र रोमाणिः यज्ञस्याङ्गं विदन्वदः कुशकाशस्त एवासन् शश्वत्हरितवच्चसः ऋषियैः पराभाव्यः यज्ञक्तान् यज्ञमीतिरे कुशकाशमयं बहिर्आस्तेर्य भगवान् मनुः ऐजत् यज्ञवर्षं लप्तास्थानं यतो भुवं पश्चिस्पति नाम विबुद्ध्याः निर्दिश्य समापसत् तस्यां प्रविष्टभवनं तावत्प्रियविनाशनं सभाद्य सप्रजः कामान् बुभुजे अन्य अविरोधतः संज्ञे मानसत्कृतिः शस्त्रिभिः सुरकायकैः प्रत्युषेषु अणुपत्येन हृदा शृण्वन् हरेः कदाः यष्टाद योगमायास मुनिम स्वायंभुवं मनुं यदा भ्रंशयितुं भोग न शेखुर्भगवत्परं अयादयामास्तस्यासन् यामा स्वान्तरयापनाः सद्वतध्यायदपिष्टः कुर्वत कलाः स एवं स्वान्तरं निन्यः युगानां जैकसप्ततिं वासुदेव प्रसंगेन परिभूत गदित्रयः शारीर मानस विद्यावैयासीय च मानवः भौतिकाश्च करं क्लेशा बाधन्ते हरिसंशयम् यपृष्ठमुनिभिः प्राह धर्मनानाविधान् शुभान् प्रणाम वर्णाश्रमाणां च सर्वबोधहितः सदा वेदत्त आदिराजस्य वनश्चरितमद्भुतं वर्णितवर्णनीयस्य तत् अवत्योदिकं शृणु इति श्रीमद्भागवते महामुनिकृते पारमंशं संविधायं तृतीयस्कन्धे द्वाविंशाध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः கோபிகாஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா. இல்லை பாரமம்சிய தர்மம் சொல்லியிருக்கே சன்னியாசிகளுக்கு உரியது இந்த பாகவதம். நம்மளெல்லாம் படிக்க வச்சிருக்கானே பகவான் நினைச்சேன். ஸ்ரீ ஹரே நமஹ ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நமஹ பாரமம்சியாம் சம்விதாயம் अदत्रयोविंशाध्यायः गोविगाजीवनस्मरणं गोविन्द गोविन्द अदत्रयोविंशाध्यायः मैत्रेयवाच पितृभ्यां प्रस्थिते सात्वे पदिमिङ्गत गोविद नित्यं पर्यचरत् प्रीत्या भवानीव भवं प्रभुं विश्रमेण आत्मशौचेन गौरवेण तमेन च शुश्रूषया सौहृदेन वाचा मदर्या च भोः प्रसृज्य कामं तम्बं च द्वेषं लोभमहं मदम् अप्रमुत्तत्यदा नित्यं देशिकांसम् अदोषयत् सवै देवर्षिवद्यस्तां मानवीं समणव्रतां दैवद्गरीयसपत्युराशासानं महाशिषः आनेन भूयसा क्षामां कर्षितां व्रतचर्यया सेवकत्कथया वाच प्रीडितः कृपया प्रवृत्त् अर्थमुवाच दृष्टमहमत्यतपमानविमानदायः शुश्रूषया परमया परया च देवक्त्या यो देहिनाम् अवयम् अतीव सुहृत् स्वदेहो नापेक्षितसमुचितक्षभिदं मदत्ते ये मे स्वधर्मनिरतस्य दमसमाधिदित्यात्मयोगविजिता भगवत्प्रसादाः तानेव दे मदनसेवनयावरुत्तान् दृष्टिं प्रपस्यः तद्राम्या अवयान् अशोकान् अन्ये पुनर्भगवतो ब्रह्मपुत्विजृम्भ विप्रंसितार्थरचना किं ऊरुक्रमस्य चित्तासि वंश विभवान् निषेधर्मदोहान् दिव्या नरैर्दुरदिगान् नृपविक्रियाभिः ये प्रमाणम् अपलाकिलयोगमाया विद्याविचक्षणम् अवेक्ष्य अधादिरासित् संप्रश्रय प्रणयविक्फला विरेशत् व्रीडावलोकबलसत् असितानना आह देवहुद्रवाच रत्तं पदत् वशैतत् अमोघयोगमायादिवेत् त्वयि विभो
तदवैमि वर्तः यस्ते अप्यताय समयः सकृदङ्कसङ्गो भूयात् तर्हि शशिगुणप्रसवत्सदीनां तत्त्वधिकत्यमुपशिक्ष यदोपदेशं येनैष मे कश्चिदो अधिरिदंसया आत्मा सिद्ध्यदिदे कृतमनोभव दर्शितायाः दीनस्तदेश भवनं सदृशं विचक्ष्व ऐद्रेवाच प्रियाः प्रियमन् व्यच्चन् कर्तमो योगमास्थितः विमानं कामकं तस्यैवाविरचिकरत् सर्वकामदुगं दिव्यं सर्वरत्नसमन्वितं सदत्युपचयोदर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालस्वावहं पट्टिकाभिः पदाकाभिः विचित्राभिरलङ्कृतं शक्तिर्विचित्रमाल्याभिर्मञ्जुषिञ्चत् मञ्जुषिञ्चत् षडङ्ग्रिभिः विपुलक्षौमकौशेयैर् नानावस्त्रविराजितम् उपद्युपरि विन्यस्तं नलियेषु पृथक् पृथक् शक्तैः कशुभिः कान्तं भज्यङ्गव्यसनासनैः तत्र तत्र निक्षिप्ता नानाशिल्पोपशोभितं महामरकतस्थल्या मित्रं वेदिभिः पात्सु पितृमदेहल्या बादं वज्रकपाटवत् शिखरेषु इन्द्रनीलेषु एव हुम्बैरधिष्ठितं चक्षुष्मत् पद्मराहाख्यै वज्रभित्तिषु निर्मितैः दृष्टं विचित्रवैदानैर्महार्थैर्हेमधोरणैः हंसपारावदभ्रातैस्तत्र निगूचितं कृत्यमाणमन्यमानः स्वान् अधिरुह्य च विहारस्थानं विश्राम संवेश प्राङ्गणाचरिः यथोपजोषं रचितैर्विस्मापनं यवात्मनः एतत्कृतं तत्पश्यन्ति नादिप्रीतेन चेतसा सर्वभूतशयाभिज्ञः प्रोवाचत् कर्तमः स्वयं निमच्यास्मिन् तदे वीरुः यमाणमिदमारुह इदं शुक्लकृतं तीर्थाम् आशिषां यापकं प्रणाम सा तत्त्वतः समादाय वचकुमलयक्षणाः सर्जं विप्रदे वासो वेणुपदांश्च मूर्तजान् अङ्गं च मलवङ्केन सञ्चन्नं सबलस्थलम् आविवेश सरस्वत्या सरस्यव जलाशयं शान्तसरसि व्यस्मस्ता सदानि दशकन्यकाः सर्वा किशोरवयसो तदसो उद्बलगन्धयः तान् दृष्ट्वा सखसोत्तायः प्रोचः प्राञ्जलयस्त्रीः वयं कर्म हरिस्तुत्यं शादिनः करवामि किं स्नानेन तां महार्केन स्थापयित्वा मनस्विनीं गुहुले निर्मले तुद्यः तदूरस्यै च मार्दः भूषणानि परात्यानि वरीयांसित् किमन्ति च अन्नं सर्वगुणोपेदं पाणं चैवामृतासमं पदादर्शस्वमात्मानं शक्विनं विरजाम्बरं विरजं कृतस्वस्त्यैनं कन्याभिः बहुमानिनं स्नानं कृतशरस्नानं सर्वाभरणभूषितं निष्कक्रियं प्रलयनं पूजत्काञ्चननूपुरं शून्यम् अत्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हारेण च महर्षेण रुचिकेन च मुखभूषितं सुहृदां सुप्रवाह स्निग्धाभाङ्केन चक्षुषा पद्मकोशस्फुरता नीलैरलकैश्च रसन्मुखं यदा सस्मार वृषभं ऋषीणां तैलं पदिं तत्र चास्ति सहस्रेभिर्यत्रास्ति स प्रजापतिः पत्युः पुरस्तात् आत्मानं श्रीसहस्रप्रदं तथा प्रसाम्यः तद्योः गतिं संशयं तत्यपद्यते तदा कृतमलस्नानं विप्राचन्तीम् अपूर्ववत् आत्मनो विप्रतिं रोधं संवेदरुचिस्तनिं इत्यादि सहस्रेण सेव्यमाणं सुवासितं त्यादपापविमानं तदा आरोहयत् अमित्रहन् तस्मिन् अणुप्तमहिमा प्रिया अणुरक्तः विद्याधरिभिरुपचीर्ण बभुर्विमाने अप्रज उत्कच कुमुद गणवान् अविच्य स्ताराभिरावृत विवोडुपदिर्नवस्तः देराष्ट्रलोक विहार कुलचलेन्द्र द्रोणेषु अनंग सहमारुद सौभकासु सिद्धिर्नदोः सिद्धिर्निबाद शिवस्पणासु रेमे चिरं तनदवल्ललान वरूदि श्रमिके सुरसनैनन्तने पुष्पपत्रके मानसे चैत्रत्ये चस रेमेः रामयारदः राजष्टृणाभिमानेन कामकेन महीयसा वैमानिकान् अत्यसेद करां लोहान् यदानिलः किं दुरापादनं देशां पुंसाम् उत्तामचेतसां तैराश्रितस्तीर्थपथश्चरणौ व्यसनाप्ययः प्रेक्षयित्वा उपभोगफलमं हत्यैः यावान् स्वसंस्थया बह्वाश्चर्यं महायोगे स्वाश्रमाह्यवर्तते विवच्य नवता आत्मानं मानितं सर्वोत्सुकां रामं निरमयन् देवः वर्षगुहान् मुहूर्तवत् तस्मिन् विमान उत्पृष्टां शय्यां रतिकरीं श्रिता न च अभुत्यतं कालं पत्यभिच्येन सङ्गता एवं योहानभावेन तं पत्यरममाणयोः शतं गिरिः शरदः कामलालस्योर्मनक् तस्याम् आदत्तः हृदयस्थां भावयन् आत्मना आत्मवित् नोदा विधाय रूपं स्वं सर्वसङ्कल्पविद्विभुः
अध स सुशिवे सत्यो देवहूति स्त्रियस्प्रजाः सर्वास्तश्चार सर्वाङ्क्यो लोकितो दुद्बलगन्धयः पदिंसा प्रव्रजस्यन्तं तदा आलक्ष्योऽसुदि सदि स्वयमनः विप्लवेन हृदयेन विदूयदा लिघन्त्यधोमुखी भूमिं पदः न गमनिष्यया उवाच ललितां वाचं निरुन्त्य अश्रुकलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यमुपबाह प्रदिशतं अदापि मे प्रबन्नायः अवयं तादुमर्हसि ब्रह्मन् दुहितृभिस्तुत्यं विमृत्या पतयः समाः कश्चित्स्यान्मेहे विषकायः त्वयि प्रव्रजिते वनम् एतावदालं कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सञ्चन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्पापयाय मे संगाय संस्कृते हेतुरसत्सु विहितो अदीया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते यः यत्कर्म धर्माय न विरागाय कल्पते न तीर्थपथसेवाय जीवन्नपि मृदो हि सः साहं भगवतो नूनं वञ्चता माया दृढं यत्त्वं विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे आविनेयवाक्यानि त्रयोविंशोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ चतुर्विंशोऽध्यायः। यजुर्वाच निर्वेदवादिनीम् एवं मनोदुहितरं मुनिः दयाळुः शालिनीमाह शुक्लाभिव्याकृतं स्मरन् ऋषिवाच मा गिदो राजपुत्रित्वम् आत्मानं प्रत्यनन्त्यते भगवंस्ते अक्षरो भगर्भं माधुरात् सम्प्रवक्ष्यते तदप्रदासि वर्तन्ते तमेन नियमेन च तपद्रविणदानश्च क्षत्रिया च स्वरं भज सत्त्वया आराधितः शुक्लः विदन्वन् मामकं यशः चेत् तदे क्रन्ति औदर्यो ब्रह्मभावनः। अद्वैवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतिः सम्यक् क्षत्राय पुरुषं कूटस्थम् आपजत् गुरुं तस्यां बहुदिने काले भगवान् मधुसूदनः कार्तमं वीर्यमावन्नौ चक्रे अग्निरिवदारुणि अबाधयंस्तदा व्योम्निः वादित्राणि गणाकणाः गायन्ति तं स्म गन्धर्वः नृत्यन्ति अप्सरसो मुदा वेदः सुमनसो दिव्यः केसरिराभवर्जितः प्रसिद्धश्च दिशः सर्वः अम्बांसिच्च मणांसिच्च तत्कर्तमाश्रमपदं सरस्वत्य परिष्कृतं स्वयंभुः साकं ऋषिभिरव्ययात् भगवन्तं परं ब्रह्म सत्येनांशेन शत्रुहन् तत्त्वसङ्ख्यानविज्ञप्त्यै जातं विद्वान् च स्वरार्थे सपादि यन्निर्विशत्तेन चेतसा तच्चिकीर्षितं प्रहृष्यमाणिरसुभिः कर्तव्यं चेदमप्यतात् ब्रह्मोवाच त्वया मे अभिषितिस्तादः कल्पिता निर्गलीकरः यन्मे सञ्चक्रहे वाक्यं भवान् मानदमानयन् एतावत्येव शुश्रूषा कार्या पितरिपुत्रकैः वाणमित्यनुमन्येद गौरवेण गुरुर्वचः इमादुहितरः सप्यदवद्वत्स सुमत्यमाः सत्यमेदं प्रभावैः स्वैर्ब्रह्मयिष्यन्त्यनेकदा अधस्तं ऋषिमुख्योऽप्यो यथा शीलं यथा रुचि आत्मजा परिदेह्यत्य यस्मिः यशोभुवि वेदाहमात्म्यं पुरुषम् अवतीर्णं स्वमायः भूतानां शेवतिं देहं पिप्राणं कपिलं मुने ज्ञानविज्ञानयोगिनः कर्माणम् उत्तरन् जडाः हिरण्यकेशवत्पक्षपद्मपुत्रपदाम्बुजः केशवाणविदे गर्भं प्रविष्टः पैडपर्तनः अविद्या संशयकृन्दिं श्रुत्वा काम विचलिष्यति अयं सिद्धगणाधीशः साङ्ख्याचार्येषु सम्मतः लौकिकविल इत्याख्यो दन्तादे कीर्तिवर्तनः यदिवाच दावौ आस्वास्य जगत्सृष्टकुमारिः सगणार्धः हंसेन यानिनः त्रिधाम परमं ययौ पदे शतत्वदौ शब्दः कर्तमस्तेन चोदितः यदोदितं स्वदहितृः प्रादात् विश्वसृजं तदः मरीचय खलां प्रादात् अनसूयाम् अदात्रये शब्दम् अंगिरसे अयच्छत् फलस्त्याय हविर्भुवं फलहाय गतिं व्यक्तं क्रदवे च क्रियां सतिं त्यादिं च प्रभवे अयच्छत् वसिष्ठायाब्दरुन्धतिम् अदर्वणे अदताच्छान्तिं यया जज्ञविदन्यते विप्रशवान् कृतत्वाखान् सदारान् समलालयत् ततस्तर्ष्यश्रद्धः कृततारा हिमन्त्यदं प्रतिष्ठानन्तिमापन्नः स्वं स्वम् आश्रममण्डलं सचावतीर्णं विकमाज्ञायः विभुदर्शवं विपिक्त उपसङ्गम्य प्रणम्य समभाषत अहो पापच्यमाननं निरये स्वैरमङ्गलैः आयण भूयसा नूनं प्रसिदन्ति ह्य देवताः बहुजन्म विभक्त्वेनः सम्यक् योगसमाधिना प्रश्नं यदन्ति यर्यः शून्याकारेषु प्रत्यत्पदं स एव भगवानत्य हेरणं नगणयिनः गृहेषु चादु ग्राम्याणां यस्माणां पक्षपोषणः स्वीयं वाक्यं व्रतं कर्तुम् अवतीर्णो असि मे गृहे शिवेश्वर भगवान् ज्ञानं भक्तानाम् आनवर्तनः तान्यवेदे अभिरूपाणि रूपाणि भगंस्तव यानि यानि च रोचन्ते स्वजनानाम् अरूपिणः
तां स्वरूपे तत्र कुबुत्सयात्त सदा विवादार्हणपादपीडम् ऐश्वर्यवैराग्य यशोवबोध विजयश्यापुत्तमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्या अणुगतप्रपञ्चम् आत्मानुभूत्या अणुगतप्रपञ्चम् स्वच्छन्दशक्तिं कपिलं प्रपद्ये अस्माभिः पदिं प्रजानामि त्वयावदीर्णानमुदात्तकामः पदवीमास्थितो अहं चरिष्ये त्वं हृदि युञ्चन्न विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्यः प्रमाणं सत्यलौकिके अथा जनि मया दत्तं यदवोचं मृदं मुने वेदन्वे जन्मलोके अस्मिन् मुमुक्षूणां दुराशयात् असङ्ख्याणाय सत्तात्वानां सम्मादाय आत्मदर्शने एष आत्मपदो अव्यक्तदष्टकालेन भूयसा तं प्रवर्तितं देहमिमं वित्ति मया कृतम् अस्य कामं मया अपृष्टः मयि संयस्तकर्मणा चित्वा सुदर्जयं वृत्तिम् अमृत्पाय मां भुज मामात्मानं स्वयं ज्योतिः सर्वभूतगुहावशं गुहाशयाम् आत्मन्यैवात्मना वीक्षः देविशोः अभिमृच्छसि मात्र आध्यात्मिकं नित्यं श्रमणेन सर्वकर्मणां वितरिष्ये यया चासु वयं चादितरिष्यति मैत्रिवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः रुदंस आस्थितः मौनम् आत्मैकशरणो मुनिः यत्सङ्गो व्यसरश्रोणिम् अणक्तिरनिकेतनः अणुब्रह्मणि युञ्चाणः एतत् सतसत परं पुनावभासे विघ्न एकभक्त्या अणुभाविदे ग्रहङ्कृति निर्ममस्य नित्यन्त समदक् सदक् प्रत्यक् प्रशान्त धीरः सन्तोर्मिर्विभोदधिः वासुदेवे भगवती सर्वज्ञ प्रत्यगात्मनि परेण भक्तिभावेन लप्तात्म मुक्तबन्धनः आत्मानं सर्वबोधेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वबोधान् हि भगवत्यविचात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे काबिलेय चतुर्विंशोऽध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द अथ पञ्चविंशोऽध्यायः श्रवणोवाच कपिलसत्त्वसंख्यात भगवान् आत्ममायया जातः स्वयम् अजः साक्षात् आत्मप्रत्यर्थये नृणां तस्य पश्मनः पुंसां परिम्नः सर्वयोगिनां श्रुतदेवस्य बोधिः तृप्यन्ति मे असवः यत्र ददत्ते भगवान् सत्यन्तात्मः आत्ममायः दानिमेः सत्यदानस्य कीर्तन्यानि अणुकीर्तये सुदुवाच तैवायण सहस्तेवं वै तैः भगवंस्ततः प्राहेदमिदरं प्रतिप्रीत अन्वीक्षित्यां प्रचोदितः मैत्रिवाच पितरिप्रस्तुते अरण्यं माधुः प्रियचिकश्रियः तस्मिन् बिन्दुसरे अवात्स्यत् भगवान् कपिलकिल अमासीनम् अघर्माणं पद्ममार्गाक्रदर्शनं स्वसुतं देवी हृत्याः तादुः संस्मरति वचः देवहृदिर्वाच निर्वाणनिद्रां भूमन् असुरेन्द्रियदर्शनात् तेन सम्भाव्यमानः प्रपन्नान्तं मम प्रभो तस्य त्वं समसो अन्तस्य दुष्टारस्यात्यभारगं सच्चक्षुर्जन्मनामन्ते लप्तं यत् तदनुग्रहात् अद्य भगवान् पुंसाम् ईश्वरः वै भवान् किल लोकस्य तमसान्तस्य चक्षुः सूर्यबोधितः अदमे देव सम्मोहम् अवापृष्टं त्वमर्हसि यो अवक्रुः अहं ममेदित्येतस्मिन् योजितस्तया तन्त्वा तदहं शरणं शरण्यं स्वकृत्य संसारधरो गुडारं विज्ञास्य अहं प्रकृते पूर्वशस्ति नमामि सद्धर्मपिताम्बरिष्टं मैत्रिवाच इति स्वमादनिरवत्यं ईप्सितं निर्नश्यसंज्ञ पुंसम् अभवद्गवत्तनं धियाविनन्त्यात्मा वदां सतां पदे अभाष ईशत्स्मितसोऽभिधाननः श्रीभगवानुवाच ईशत्स्मितसोऽभिधाननः श्रीभगवानुवाच योः आध्यात्मिकपुंसां मदो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमोवचं पुराणहे ऋषीणां शोधकामाणां योगं सर्वाङ्गनैपुणं चेतकल्पस्य बन्धाय मुक्तये चात्मनो मदं पुनेशशक्तं बन्धाय रदं वा पुंसि मुक्तये अहममभिमानोत्तैः कामलोपाधिविर्मलैः वेदं यदा मनसुप्तम् अदुःखम् अशुभं समं तदा पुरुष आत्मानं केवलं प्रकृते परं निरन्तरं स्वयं ज्योतिरनिमाणम् अखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत्य उदासीनं प्रकृतिं च हदोतिसं न युज्यमानया भक्त्या भगवत्यखिलात्मनि चतुर्षु अस्ति शिवपन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमचरं पाशं प्रसङ्गाचरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारम् अपावृतं तितिक्षवः कारुणिकः सुहृदः सर्वदेहिनाम् अजःशत्रवः शान्ता साधवः साधुभूषणाः मय्यानन्देन भावेन भक्तिं कुर्वन्ति यदृढं तत्त्वे त्यक्तकर्माणस्त्यक्तस्वजनबान्धवाः पदाशया पदामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधस्ताभा नैदन्मत्करचेतसः
तयेदे साधवः सात्वे सर्वसङ्गवर्जितः सङ्गस्तेश्वरप्राप्त्या सङ्गदोषहराहिदे ततां प्रसङ्गर्ममं विद्य संविदो भवन्ति षत्कर्णरसायनकरः तद्दोषणातास्म अभवर्गवत्मनि भक्तिर अनुक्रमिष्यति भक्त्या पुमाञ्चाद विराग इन्द्रियात् दृष्टसुतान्मत्तचनानुचिन्तया चित्तस्य यत्तु ग्रहणे योगयुक्तः यदिष्यतिः रुचिविद्योगमार्गैः असेव्यायं प्रकृतिर्गुणानां ज्ञानेन वैराग्य विजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानं विहावरन्ते देवभद्रवाच पाचित्पयुचिता भक्तिः कीदृशी मम गोचरा यया पदं दे निर्वाणम् अंजसान् अश्नवा अहम यो भगवद्बाणः निर्वाण आत्मस्तयोदितः कीदृशकदि चाङ्गानि तदसत् अवबोधनं तदे तन्मे विजानीहि यदाहं मन्दतिर्हरेः सुखं वा बुद्ध्यः दुर्बलं योषा भवदनुग्रहात् यदिवाच विदित्वात्तमः कपिलः मातृत्तम जातस्नेहो यत्र तन्वाभिजातः तत्त्वाम्नायं तत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिविधानयोगं श्रीभगवानुवाच देवानां अनुष्टभिकर्मणां यत् सत्तः यवैक मनसो वृत्तिः स्वाभाविकी तुया अनिमित्तबाहुवतिः भक्तिः सिद्धगरीयसी जरयत्याशियाकोशं निघृणमनलो यदा नैकात्पदां मे स्पृहयन्ति केचित् मत्पाद सेवाभिरदामधिघा ये अन्योन्यतो बाहुवदा प्रसज्य सभाषयन्ति मम पौरुषाणि पश्यन्ति देमे रुचिराण्यम्ब सन्तस्प्रसन्न वक्ता अरुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साहं भाषस्पृहणीयं वदन्ति दर्शनीय अवयवे उदार विलासा अशिक्षित वामसुक्तिः कृतात्मनो हृतप्राणां च भक्तिरनिच्छतो मे कलिमन्वीं प्रयुङ्क्ते अदो विभूति मम माया विनस्ताम् ऐश्वर्यम् अष्टाङ्गम् अनुप्रवृत्तं श्रियं बाहुपतिं वास्पृह्यन्ति वक्त्राम फलस्य मे ते अष्टपदे तु लोके न कर्किचित् मत्परः शान्तरूपे रङ्क्ष्यन्ति नो मे अनिमिषो लेडिहेदिः तेषामहं प्रियम् आत्मा सुतस्य सखा गुरु सुहृददैवमिष्टम् इमं लोकं तदैवामुम् आत्मानम् उपयायिनम् आत्मानमनु ये च ये राय पशवगृहः विसृज्य सर्वान् अन्यांश्च मामेव विश्वतोमुखं भजन्त्यनन्यया भक्त्यः तन्मृत्योरधिपार्ये नान्यत्र मद्भगवतः प्रधानपुरुषे स्वरात् आत्मानः सर्वभूतानां भयं तीव्रं निवर्तते तद्भयात् वादिवादोऽयं सूर्यस्तपति मद्भयात् वर्षदिन्द्रो दहत्यग्निर्मृत्युरश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलमिहे प्रविशन्ति अकुतोभयम् एतावनेव लोकास्मिन् पुंसां निःश्रयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितां तृतीयस्कन्धे काबिलेवाक्यानि पंचविंशाध्यायः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द षड्विंशोऽध्यायः श्रीभगवानुवाच आदि सम्प्रवक्ष्यामि तत्त्वानं लक्षणं पृथक् यत्कृत्वा विमुच्येत पुरुषप्राकृते गुणैः ज्ञाननिश्रयसाध्यायः पुरुषस्य आत्मदर्शनं यदाहुर्वर्णयः तत्त्वः हृदये क्रन्ति वेदनम् अनतिरात्मा पुरुषो निर्गुणः प्रकृते परः प्रत्यक्तामः स्वयं ज्योतिर्विश्वं येनः समन्वितं श्रीकेश प्रकृतिं सूक्ष्मान् दैवं गुणमयं विभुः यत्र च एव उपगताम् अभ्यपत्यते लीलया गुणैर्विचित्रः सुजितं श्रद्धोभः प्रकृतिं प्रजाः विलोक्य मुमुहे सत्यस इह ज्ञानगुहया एवं पराविद्यायेन कर्तृत्वं प्रकृते पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तपस्य संस्कृते पन्तः पारतन्त्र्यं च तत्कृतं भवत्यहर्तुर्यशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृते परं देवभद्रवाच प्रकृते पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणं योऽस्य सततश्च यदात्मकं श्रीभगवानुवाच यत्र त्रिगुणम् अव्यक्तं नित्यं सतात्मकं तदानं प्रकृतिं अविशेषविशेषवत् पञ्चभिः ब्रह्मः चतुर्भिर्दशभिस्तदा एतच्चतुर्विंशतिकं गणं प्रातानिकं विदुः महाभूतानि पञ्चैव भूरावो अग्निवरुणवः तन्मात्राणि च तावन्ति गन्धादीनि
मे इन्द्रियाणि दशश्रोत्रम तृप्त रसननासिकाः वाक्करो चरणं नेत्रम वायुर्दशम उच्यते मनो बुद्धिरहङ्कार चित्तमित्यन्तरात्मकं तदुत्तर लक्ष्यते वेदो तद्वृत्या लक्षणरूपया वेदावनेव संख्यातो ब्रह्मणः सगुणस्य सन्निवेशः मया प्राप्तो यः कालः पञ्चविंशतः प्रभावं पौरुषं प्राहुः कालमेघे यदो भयम् अहङ्कारविमूढस्य प्रकृतिमीयुषः प्रकृतिगुणसाम्यस्य निर्विशेषस्य मानवी चेष्ट यदस्य भगवान् काल इत्युपलक्ष्यतः अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्यस्य सत्त्वानां भगवानात्ममाय दैवात् शुभधर्मिण्यां स्वस्यां योनो परपुमान् आदत्य बीजं सासूद महतत्वमिति हिरण्मयं तस्मात्मगतं व्यञ्जन् कूटस्थः जगदङ्कुरः स्वतेजसा अविबत् तीव्रम् आत्मप्रस्पावनं तमः यत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदा वासुदेवाख्यं चित्तं तन्महतात्मकं स्वच्छत्वम् अविकारित्वं शान्तत्वं यदि चेतसः वृत्तिविलक्षणं प्रोक्तं यदाभं प्रकृतिपराः महतत्वात् विकुर्वाणात् भगवद्गीतासम्भवात् क्रियाशक्तिरहङ्कार स्त्रिविधः समपत्यतः वैकारिकस्तेजसश्च तामसश्च यदोभवः मनसश्च इन्द्रियाणां च बोधानं महतामपि सहस्रशिरसं साक्षात्यमनन्तं प्रचक्षते सङ्घर्षप्राप्तिं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरं विमूढत्वं यदि वा स्यात् अहङ्कृतेः वैकारिकात् विकुर्वाणात् मनसत्वम् आजायत यत् सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यत् पितुर्षणिरोक्ताख्यं ऋषिकाणाम् अधीश्वरं शारदेन्दीवरस्यामं सम्प्राप्त्यं योगिभिः शनैः तैजसात्विकुर्वाणात् बुद्धितत्त्वम् अभूत् सति द्रव्यस्फुरणविज्ञान इन्द्रियाणाम् अनुग्रहः संशय अधः विपर्यासो व्यत्ययः तदेव च स्वाभ इत्युच्यते वृत्तलक्षणं वृत्तितः पृथक् तैजसान् इन्द्रियाण्येवः क्रियाज्ञान विभागसः प्राणं यः क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तिदा कामशास्त्र विकुर्वाणात् भगवत् बीजचोदितात् शब्दमात्रम् अभूत् तस्मान् नव श्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य दृष्टलिङ्गत्वमेव च तन्मात्रत्वं च तपसो लक्षणं कवयो विदुः भूतानां चित्रतातृत्वं बहिरन्तरमेव च प्राणेन्द्रिया आत्मदिष्ण्यत्वम् अवसो वृत्तलक्षणम् अवसः सप्ततन्मात्रात् कालगत्या विकुर्वतः स्पर्शो अभवत्तयोः वायुस्तत् स्पर्शस्य च सङ्ग्रहः मृदुत्वं कठिनत्वं च सौत्यम् उष्णत्वम् एव च एतस्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्पदः चारणं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशक्तयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरिदात् अभूत् समुत्थितं ततस्तेजश्चक्षु रूपवलम्बनां द्रव्यप्रतित्वं गुणतः व्यक्तिसंस्थात्वम् एव च तेजस्त्वं तेजसः सात्विः रूपमात्रस्य वृत्तयः द्योतनं पशनं पाणं मदनं हिमवर्तनं तेजसो वृत्तयस्तेदाः शोषणं क्षुत्रेव च रूपमात्रात् विकुर्वाणात् तेजसो दैवचोदितात् रूपमात्रम् अभूत् तस्मात् अम्बो जिह्वारसग्रहः कषायः मधुरस्तिक्तः अद्पम्ल इति नैकदा भौतिकानां विहारिणः सः रसयैको विविद्यते वेदनं पिण्डनं तृप्तिः प्राणानाप्यायनोन्तनं ताववणोदः भूयस्त्वम् अम्बसो वृत्तियस्तिमाः रसमात्रात् विकुर्वाणात् अम्बसो दैवचोदितात् गन्धमात्रम् अभूत् तस्मात् वृत्तिः प्राणस्तु गन्धकः करम्बभूति सौरभ्या स्थान्तोर्प्राम्लादिभिः पृथक् तर्य अवयववैषम्याद् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सविशेषणं सर्वसत्त्वगुणोपेदः पृथिवीवृत्तिलक्षणं नवोगुणविशेष अर्थः यस्यः तत्सोत्रमुच्यते वायुगुणविशेष अर्थः यस्यः तत्स्पर्शनं विदुः तेजगुणविशेष अर्थः यस्य तच्चक्षुरुच्यते अम्बोगुणविशेष अर्थः यस्य तत्रसनं विदुः भूमिर्गुणविशेष अर्थो यस्य च घ्राण उच्यते परस्य दृश्यते धर्मः च समन्वयात् अतो विशेष भावानां भूमावेवोपलक्ष्यते यदन् असंहत्य यदा महदादीनिः सप्तकै कालकर्मगुणोपेदः जगदादिप्रभाविशत्
ततस्तेन अणुचित्तेत्यो प्रत्यक्त्य अण्डमचेदनं उत्थितं पुरुषो यस्मात् उदतिष्ठत् असौ विराट् वेदन्तं विशेषाख्यं समवेत्तैर्दशोत्तरैः त्वयादिभिः परिवृतं प्रधानेनावृते बहिः यत्र लोहः विधानो अयं रूपं भगवतो हरिः हिरण्मया दन्तकोशात् उत्थाय सलिलेशयात् समाविश्य महादेवो बहुधा निर्विभेदयस्कं सर्वत्यादास्त्य प्रथमं मुखं वाणी ततो अभवत् वाण्यः वाक्ततो नासे प्राणो अधो पुराण वेदयोः प्राणत्व वायु अविद्येदम् अक्षिणी चक्षुरेदयोः तस्मात् सूर्योः व्यभित्येदाम् अर्णश्रोत्रं ततो दिशः निर्विभेद रजस्त्वं रजस्त्वक् रमस्पर्शवा अतियस्ततः अतः औषधयश्चासन् कृष्णम निर्विभेदे ततः वेदस्तस्मादापः आसन् निर्विद्यत वै गुदं गुदात् अवाणश्चः मृत्युर्लोकभयङ्करः अस्तोच्च निर्विद्यतम फलं ताप्यं ततस्पराट् पादोच्च निर्विद्यतम कतिस्थाप्यं ततो हरिः नाच्यास्यः निर्विद्यन्ते ताप्यो लोहितम् आमृतम् अत्यसतः समपपन्न उदरं निर्विद्यतः क्षुत्पिपासि ततस्यादां समुद्रस्तेदयोरभूत् पादस्य हृदयं भिन्नं हृदयान्मन उत्थितम् असश्चन्द्रमा जातो बुद्धिर्विरहं पदिः अहङ्कारस्ततो चित्तं चैत्यस्ततो अभवत् वेदैह्यप्युत्थिता देवः नैवास्योत्तापणे असगन् पुनराविविशो काणिः तमुत्पादयितुं क्रमात् अक्षिर्वाचा मुखं वेजहे नोदृष्ट तथा विराट् प्राणेन नासिके वायो नोदृष्ट तथा विराट् अक्षिणी चक्षुषा आदित्यो नोदृष्ट तथा विराट् श्रोत्रेण कर्णोच्च दिशो नोदृष्ट तथा विराट् येदे हि अप्युत्थिता देवः नैवास्योत्तापणे अशगन् पुनराविविशुः काणिः समुत्पादयितुं क्रमात् भक्ष्णिर्वाचा मुखं वेजहे नोदर्श तथा विराट् प्राणेन नासिके वायो नोदर्श तथा विराट् अक्षिणी चक्षुषा आदित्यो नोदर्श तथा विराट् श्रोत्रेण कर्णोच्च दिशो नोदर्श तथा विराट् पथिं रोमभिरोषत्यो नोदर्श तथा विराट् रेदसा शिष्टमावस्तु नोदर्श तथा विराट् बुधं मृत्युरभानेन नोदर्श तथा विराट् हस्ताभिन्द्रो बलेन एव नोदर्श तथा विराट् विष्णुगत्यैव चरणो नोदर्श तथा विराट् नाडिनत्व लोहितेन नोदृष्ट तथा विराट् शत्रुत्यां उदरं सिन्धुर् नोदृष्ट तथा विराट् हृदयं मनसा चन्द्रो नोदृष्ट तथा विराट् बुद्ध्या ब्रह्माभि हृदयं नोदृष्ट तथा विराट् रुद्र अभिमत्या हृदयं नोदृष्ट तथा विराट् चित्तेन हृदयं चैत्यः क्षेत्रस्य प्राविशत्यता विराट् तथैव पुरुषः सरलात् पुरतिष्ठत यदा प्रसक्तं पुरुषं प्राणेन्द्रियमनोमदीयः प्रभवन्ति यदा येनः नोत्पादं नोत्तापयितुं वोजसा तमस्मिन् प्रत्यगात्मानं योग-प्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे आविलेये तत्त्वसमाम्नाये षड्विंशो अध्यायः। श्री हरे नमः श्री हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्री हरे नमः श्री हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। ராம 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 ராம. அடுத்த பகுதியில் மேலோட சரித்திரங்களை பார்க்கலாம். கபில உபாக்கியானம் 27வது இப்போ ஆரம்பிக்கணும். 26 அத்தியாயம் முடிஞ்சிருக்கு. 27வது ஆரம்பிக்கணும். 27வது அத்தியாயம் ஆரம்பிக்கணும். அடுத்த பகுதியில் பார்க்கலாம். கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா. ராம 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 ராம.